गुरुवर्य सुप्रभातं सर्वेषां। अद्य किं करणीयम् इत्युक्ते आगामि सत्रेषु अस्माभिः कतिचन भागाः संहितातः अनन्तरं ब्राह्मणात् ततः परम् आरण्यकात् अन्ते उपनिषदश्च चतुर्ष्वपि विभागेषु ऋग्वेदस्य कानिचन सूक्तानि स्वीक्रियन्ते, तत्र विवरणादिकं दास्यते। ततः पूर्वं तत्र एकः उपोद्घातरूपेण संहिता ब्राह्मण आरण्यक उपनिषद् रूपेण विभागविषये अपि किञ्चित् वक्तव्यम् अस्ति। तदद्य प्रारभामहे। अतः इयत्पर्यन्तं किं सञ्जातम् इत्युक्ते एतदेकं सम्मरी रूपेण एवं वक्तुं शक्यते। ऋग्वेदे किमुच्यते इति विषये स्तोत्रशस्त्रेषु यज्ञे प्रयोगः अस्ति। तद्विहाय इष्टप्राप्ति अनिष्टनिवारण उपायेषु यज्ञेषु तत्र च काम्येष्टयः स्वस्य कृते पूर्वतनं सामाजिकरूपेणापि शक्यते कर्तुं यज्ञेषु उभयथापि प्रयोगो भवति। अनन्तरं धर्मबोधनं क्रियते वेदेषु, तथैव जीवनविषये बहवः उपदेशाः तत्र लभ्यन्ते अस्माकं। तत्र प्रथमतया आशावादः, नैराश्यस्य प्रसंगो नास्ति, सर्वदा सम्यगेव भविष्यति इति मनसि या आशा उदेति ततावत् वेदेभ्यः एव आगच्छति। आस्तिक्यं यद्यपि किञ्चित् अदृष्टं नास्ति इति न वदामः। अदृष्टमपि अस्ति इत्येव, आत्मादिकम् अस्ति, परलोकादिकम् अस्ति, वेदे अस्माकं श्रद्धा अस्ति ये चिन्तयन्ति तेषाम् आस्तिक्यविषये वेदेषु बहु लभ्यते। त्रयी इति तत्र आधिभौतिक आधिदैविक आध्यात्मिकस्तरेषु वेदोक्तवाक्यानां सर्वेषां विभिन्नप्रकारेण अर्थः ग्रहीतुं शक्यते। अतः कुत्रचित् प्रत्यक्षदृष्टम् अनुभूतमपि वेदः वदति चेत् तत्र दैविकांशः आध्यात्मिकांशः एव ग्राह्यः, यद्यपि दृष्टं स्यात् भौतिकांशः इति। अतः त्रयीत्वं वेदेषु सर्वत्र भवति। अनयोः सामरस्यञ्च भवति। यद्दृष्टं तद्विरोधि नास्ति, यददृष्टं दृष्टस्य अनुकूलत्वेनैव अदृष्टमपि भवति। दैव आध्यात्मिकस्तरेष्वपि यत् तत्र वेदेषु उपदिश्यते तत्तु दृष्टप्रपञ्चात् न विरुध्यते। अतः तत्र सामरस्यं भवति, समरसत्वं। यद्दृष्टं तदधिकतया किञ्चित् ज्ञास्यते, दृष्टं न अपलापः क्रियते। दृष्टस्य अपलापो न भवति, किन्तु दृष्टस्य अधिक अंशाः योज्यन्ते। अतः समरसत्वेनैव त्रयी तत्र वेदेषु कार्यं करोति। ऐहिक आमुष्मिक समतोलनमप्युक्तं, न केवलं मोक्षविषये न केवलं ऐहिकविषये, उभयमपि मिलित्वैव अपेक्षितं। विभिन्नदशासु प्रत्येकस्य व्यक्तेः यदा यदनुभवः तदनन्तरं किं तेन इष्यते इत्यत्र भेदः भवति। सर्वेषां कृते ऐहिकमपि अपेक्षितम्, आमुष्मिकमपि अपेक्षितम् इति श्रुतिः बोधयति। विनयः अपेक्षितः, भक्तिरपेक्षिता इत्यादि तत्र यतः दैवावलम्बनं प्राधान्येन उच्यते। उद्यमः अपेक्षितः, यावता प्रयत्नः क्रियते प्रवृत्तिर्भवति तावता फलं भवति। ऋजुभावेन कार्यं कर्तव्यम् इति बोधयति। आर्जवं तत्र त्रिकरणानाम् ऐक्यम् आर्जवम् इत्युच्यते। मनो वाक् कायानाम् ऐकरूप्यम् आर्जवम् इत्युच्यते। मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम् इति। आर्जवं नाम यथा चिन्तयति तथैव वदति तथैव करोति इति स्यात्। यद्धि मनसा ध्यायति तद्वाचा वदति तत्कर्मणा करोति इति श्रुतिर्वदति। आर्जवम् अपेक्षितं। तर्हि अभीष्टसिद्धिः अवश्यं भवति। यद्यदभीष्टं धर्म अर्थ काम मोक्षेषु चतुर्ष्वपि यदभीष्टं तस्य सिद्ध्यर्थम् उपायाः उच्यन्ते। एवम् अनिष्टनिवारणम् इत्यादि, इष्टप्राप्ति अनिष्टनिवृत्ति पूर्वम् उक्तम् अस्माभिः। तदर्थम् एतत्तु यत्पर्यन्तं यद्गतं तस्य संग्रहः संक्षेपः। अतः इदानीं विनियोगाः। गुरुवर्य प्रश्नद्वयं। प्रथमं तु शस्त्रम् अर्थात् आयुधं किल? स्तोत्रशस्त्रेषु अर्थात् किम्? नास्ति। तत्र यत्र देवानाम् आह्वानं स्तोत्रं
विना गानं भवति तस्य शस्त्रम् इति नाम गानेन सहितस्य स्तोत्रम् इति नाम यज्ञेषु सामगैः यदुच्यते तत् स्तोत्रम् होतृभिः यदुच्यते तत् शस्त्रम् शंस्यते शंसनं नाम तदपि स्तोत्रस्य प्रशंसा क्रियते देवानां प्रशंसा क्रियते न तु गानेन देवानां स्तोत्रं क्रियते गानरूपेण तदेव भेदः तत् उद्गाता स्तोत्रं वदति होता शस्त्रं वदति अतः तत्र शस्त्रम् इत्यस्य आयुध इति नाम नास्ति वेदे ऋग्वेदमन्त्राणां यज्ञे प्रयोगः देवानाम् आह्वानसमये आहूय ते यदा तत्र उपस्थिताः तेषां तृप्त्यर्थं गानं क्रियते सामवेदिभिः अतः तत्र अत्र शस्त्रशब्दस्य शंसनं गुणस्तवनं गुणिनिष्ठ गुणाभिधानम् इति तत्र उच्यते मीमांसकैः गुणिनिष्ठ गुणाभिधानं स्तोत्रं शस्त्रम् उभयमपि शस्त्रं ऋग्वेदिभिः क्रियते स्तोत्रं सामगैः क्रियते अतः तत्र शस्त्रम् इत्यस्य आयुधम् इत्यर्थः नास्ति धन्यवादः पुनः सामरस्यम् इति कश्चित् उदाहरणम् अस्ति वा हा तत्र किमुच्यते यदत्र अस्मिन् लोके कश्चन विना मन्त्रज्ञानं कार्यं करोति तदेव मन्त्रसहितं कश्चित् करोति यदेव विद्यया करोति श्रद्धया उपनिषदा तदेव वीर्यवत्तरं भवति इति श्रुतिर्वक्ति कश्चन केवलम् अग्निम् अग्नित्वेन भूतत्वेन स्वीकृत्य किञ्चित् कार्यं करोति तस्य फलं परिमितम् अस्मिन् लोके एव भविष्यति यदि स एव अमुष्मिन् लोके किञ्चित् फलं लब्धुं तमेव अग्निम् अपि तु देवत्वेन यदि उपतिष्ठते तत्र अग्नि उपस्थानमन्त्रेषु एवम् उच्यते यथा कश्चन राजानं प्रति गत्वा याचकः स्व अभीष्टं याचयित्वा लभते तस्य तावत् केवलं परिमितं फलं तच्च राज्ञः भावानुसारं भवति मूड कस्मिंश्चित् दिने राज्ञः मनस्थितिः सम्यक् नास्ति तर्हि सा एनं निराकुर्यादपि तथा लोके भवितुं शक्यते अपि तु वेदेषु वेदोक्तत्वात् देवतानां तेषामपि निर्बन्धोऽस्ति यथा यजमानस्य भवति अत एव तत्र उपस्थेयोऽग्निर्नोपस्थेया इत्याहुः इति श्रुतिर्वदति अग्ने उपस्थानं करणीयं वा न वा इति विचारितवन्तः ऋषयः तत्र प्लुतः अपि प्रयुक्तः श्रुतौ विचार्यमाणानां प्लुतः इति तत्र श्रुतिरेव एवं वक्ति प्रतिदिनं प्रातः मध्याह्ने सायङ्काले त्रित्रयमपि वारत्रयमपि देवतान् प्रति एतद् देहि एतद् देहि एतद् देहि इति प्रतिदिनं प्रार्थनेन तेषां कोपः भविष्यति वा न वा इति पृष्ट्वा बहुवारम् एषः मां क्लेशयति इति सः चिन्तयेत् तर्हि श्रुतिर्वदति ऐहिकराजावत् भविष्यति तर्हि देवाः अपि तथा न शक्यते एतत् तेषां स्तोत्रमस्ति स्तोत्रेण तुष्यन्त्येव अधिकस्तोत्रेण अधिकमेव फलं भवति इति श्रुतिर्वदति तत्र दैवांशत्वात् फले अविनाभावः यदि केवलम् ऐहिकं तत्र फले सन्देहः शक्यते कदाचित् दीयते कदाचित् न दीयते कदाचित् अधिकं याचकानां संख्या अस्ति चेत् तर्हि विभागोऽपि भविष्यति अपि तु दैवविषये तथा न भविष्यति सर्वेषां सममेव फलं दास्यते यदि 100 जनाः 1000 जनाः यागादिकं कुर्वन्ति अतः तत् सामरस्य विषये श्रुतिरेतदर्थं वदति यद्यपि दृष्टं किञ्चित् अदृष्टेन योजितं चेत् अंशद्वयं फलस्य अविनाभावः द्वितीयं तत् फलस्य आधिक्यमपि भवति यावद् दत्तं तावदेव भवति इति न यावदेका देवता कामयते यावदेका तावदाहुतिः प्रथते इति यद् दत्तम् अस्माभिः तद् वर्धते देवतायाः इच्छानुसारम् अतः फलेपि आधिक्यं भवति तत् श्रुतौ एवं तत्र ब्राह्मणवाक्येषु तद् लभ्यते अस्माकम् अग्रे तदपि पश्यामः यदा अस्माभिः ब्राह्मणवाक्यस्य विवरणं स्वीक्रियते तत्समये एतत् पश्यामः स्पष्टं वदति श्रुतिः एतदर्थम् एतत् करणीयम् एवं करणेन एतद् भवति अतः मया तत् योजितं तत्तु सम्मरी रूपेण संक्षेपेण यदुक्तं तत् ग्रहणार्थं लिखितमस्ति So if I was looking for a word in English for Samarasyam, what would it be? Harmony is one possibility. It's Harmony, actually okay.
Yeah, balance. Okay, in simple sense, it is a balance, but then it is more than a balance. Okay, it could be maybe harmony possible. Okay, Okay. or I don't know, maybe symphony kind of thing. Maybe if there is something that is coming close to saying two different things merged together without any boundary being seen. That is the kind. So if I worship Agni as the Bhautika Agni, and then I project the Daiva Amsha on it, which is Adrishtam, then No, the Pala. you take this fire himself as Daiva, then both are Uh-huh. there. See, it cannot go without the physical aspect. But Oh. you only concentrate on the higher aspect, the lower aspect automatically come. Like if you want to plant a tree for getting the fruit, then you will naturally get the leaves, the fruits, or the shade, etc. Yeah, they are lower stages, earlier stages than what you have asked for. Yes, yes. तत्र Okay, got it. एतदर्थं मया प्रयुक्तं वेदान्तेपि सामरस्यं हि सायुज्यं वदन्ति ब्रह्मवादिनः इत्युच्यते मोक्षस्यापि सामरस्यम् इत्येव शब्दः प्रयुज्यते सायुज्य शब्दः प्रयुज्यते ब्रह्मणः सायुज्यं सलोकताम् आप्नोति सायुज्य शब्दस्य सामरस्यं समः रसः येषां तद्भावः सामरस्यम् इति सर्वेषामपि अत्युत्तमं निरतिशयं फलं यदा लभ्यते तदपि सर्वेषां समत्वेन भवति सामरस्यं तर्ह्येव असूयादिकं न भविष्यति यदा सामरस्यम् अस्ति तर्हि स्टेबिलिटी भविष्यति तदर्थमेव वेदेषु सामरस्यम् इति तद् सामरस्यस्य विशेषः एतदर्थं भवति यदि 10 जनाः सन्ति 100 जनाः सन्ति 1000 जनाः सर्वेषाम् एकरूपं फलम् अस्ति चेत् तर्हि परस्परं सङ्घर्षादिकं न भवति तर्हि तत्तु स्थायी भविष्यति चिरं तिष्ठति अतः शाश्वतं फलं किमपि समरसमेव भवति इत्यर्थः भवतु धन्यवादः समीचीनम् अग्रे पश्यामः इदानीं तत्र संहिता ब्राह्मण आरण्यक उपनिषद्भेदेन विभागः करिष्यते अस्माभिः तत्र प्रथमं ऋग्वेदे 21 शाखाः सन्ति इत्युच्यते कुत्रचित् संख्यायां न्यूनाधिकभावोऽपि दृश्यते प्रधानतया 3 ग्रन्थेषु वेदानां विभागः अस्माकं लभ्यते एकः चरणव्यूहः इति चरणव्यूहग्रन्थः चरणं नाम शाखाः वेदे अनुष्ठानार्थं यः शाखाविशेषः स्वीक्रियते तद् आचरणार्थम् उपयुक्तं चरणम् इति यथा आपस्तम्भीयं मन्यते आशुलायनीयं मन्यते जैमिनीयं मन्यते एवं रूपेण अतः चरणं चरणम् इति शाखानां निर्देशः चरणव्यूहः व्यूहो नाम विभागः प्रथमं चतुर्धा वेदानां विभागः प्रतिवेदं शाखानां विभागः तदर्थम् एकः ग्रन्थः अस्ति सः चरणव्यूहः इत्युच्यते सूत्ररूपेण विद्यते चरणव्यूहमिति चरणव्यूहस्य व्याख्या अपि लभ्यते चरणव्यूहः एकः प्रमाणभूतः शाखानां संख्यासु शाखानां नामसु तथा शाखानां कस्मिन् देशे तेषां प्रचारः इत्यादि ज्ञातुं द्वितीयः विष्णुपुराणे वर्तते विष्णुपुराणे वेदानां विभजनं साक्षात् पराशरः वदति मम पुत्रः व्यासः भगवदंशः सन् वेदानां विभागं कृत्वा महाभारतादिकं विलिख्य ब्रह्मसूत्राण्यपि निर्माय लोके सर्वविधं ज्ञानं प्रसारयिष्यति अहं पूर्वस्मिन् कल्पे व्यासः आसम् इदानीं पराशरः सञ्जातः इत्यादि तत् विष्णुपुराणे उच्यते विष्णुपुराणे वेदानां विभागः लभ्यते तद्विषयक विवरणं सर्वं तत्र लभ्यते तृतीयं महाभारतेपि वेदानां विभागः कश्चन तत्र व्यासकृतं तत्र विव्रियते तत्र एतत् तृतीये कुत्रचित् न्यूनाधिकभावः विद्यते कुत्रचित् अधिकं कुत्रचित् न्यूनं कुत्रचित् विभिन्ननामान्तरमिति तत्सर्वं तत्र मया तावत् तत्र मैसूरुनगरतः ऋग्वेदस्य सायणभाष्यस्य कन्नड अनुवादः यः इदानीं लभ्यते तस्मात् एतत् सर्वं गृहीतमस्ति तत्र ते आधारपुरस्सरं सर्वं दत्तवन्तः केवलं कन्नडभाषायाम् अस्ति इत्येव क्लेशः नो चेत् सर्वेषां बहु उपकाराय भविष्यति रेफरेन्स् कृते अत्यन्तम् अमूल्यमस्ति स ग्रन्थः तस्मात् अहं स्वीकृतवान् यद्यपि प्रधानांशाः मया संस्कृतीकृताः अन्ये अंशाः कन्नडे एव भवन्ति अपि तु कदाचित् कस्यचित् सौकर्यमस्ति चेत् ज्ञातुं शक्यते अपि तु तैः सर्वत्र यद्यद् विद्यते तदेकत्र सङ्कलितं
तस्मात् एतत् गृहीतम् अतः तत्र शाखानामपि तत्र एवं भेदस्तैः क्रियते पञ्च अवान्तरशाखाः भवन्ति शाकलशाखा इत्येकस्मिन् आहत्य 27 पर्यन्तं शाखानां नामानि लभ्यन्ते अस्माकं तेषु विभागोऽप्यस्ति प्रधानशाखाः तेषाम् अवान्तरशाखाः इति तत्र शाकल्यशाखा अद्यत्वे यदस्ति शाकलशाखा इत्येव उच्यते अस्माभिः शाकलशाखायां पञ्चविभागाः सन्ति मुद्गलशाखा गालवशाखा शालीयशाखा वात्स्यशाखा शैशिरीयशाखा इति एवं पञ्चविभागाः शाकलशाखाः भेदभूताः प्रभेदभूताः एवं बाष्कलशाखा इत्यन्या अस्माभिः तद्दिने पूर्वं दृष्टमस्ति केवलं केषुचित् सूक्तेष्वेव भेदोऽस्ति अनयोर्मध्ये तद्विहाय प्रायेण उभयोः एकरूपमस्ति इति दृष्टम् तत्रापि चत्वारः अन्तर्विभागाः सन्ति बौद्धशाखा अग्निमाठरशाखा पराशरशाखा जातूकर्ण्यशाखा इति बहुभ्यः शाखाभ्यः तत्र तत्र ग्रन्थेषु अस्माकं कुत्रचित् उल्लेखो लभ्यते यथा मध्वाचार्यकृत ब्रह्मसूत्रभाष्ये कुत्रचित् एतैः माठरशाखातः कश्चन वाक्यं तत्र उदाह्रियते एवं तत्र दृश्यते पैङ्गिशाखा इत्यस्ति तस्मादपि तैः उद्धृतम् अस्ति अतः विभिन्नशाखानां नामानि कञ्चित् लभ्यन्ते सम्पूर्णशाखा न लभ्यते ऋषीणां स्मरणं क्षेमाय भवति तदर्थम् अस्माभिः ज्ञायते तृतीयम् आश्लायनशाखा इत्यस्ति तत्र विभागः अन्तर्विभागः न लभ्यन्ते अस्माकं शाङ्खायनशाखा इत्यस्ति तत्र चतुर्धा विभागः तत्र उल्लेखः लभ्यते यत्र उल्लेखोऽस्ति तत्सर्वं तैः एकत्रीकृतं ग्रन्थे अनन्तरं ते दर्शितवन्तः कुत्र किम् उल्लेखः लब्धम् इत्यपि तैः प्रदर्शितं तदेव विवरणं तत्र कन्नडभाषया यदि पठ्यते तर्हि समयापेक्षा अधिका भवति इति मया अत्र न क्रियते शाङ्खायनशाखायां शाङ्खायनं कौशीतकी महाकौशीतकी शाम्भव्यम् इति चतुर्धा विभागः उल्लेखेन दृश्यते एतैः तत् उल्लेखपुरस्सरमेव प्रदर्शितमस्ति अस्मिन् ग्रन्थे एवं लब्धम् अतः एवम् अस्ति इति ऊह्यते अनन्तरं काश्चन शाखाः केवलं तत्तन्नाम्ना श्रूयन्ते तस्य विभागादिकं न श्रूयते माण्डूकेयशाखा इति अनन्तरम् एते वदन्ति कस्य कः शिष्यः आसीत् केन क्रमेण तदागतम् अतः प्रायः कुत्र कस्य विभागः आगतः स्यात् इत्यपि एतैः तत्र निर्दिष्टं माण्डूकेयशाखा इत्येकं बह्वृचशाखा इत्येव बह्वृचो नाम सर्वेषां ऋग्वेदिनां बह्वृचाः इति सामान्यनामाप्यस्ति अपि तु तत्र कश्चन बह्वृचः इत्येव नाम्ना आसीत् तेन प्रवर्तितं बह्वृचशाखा इत्येव एका उल्लिखिता विद्यते पैङ्ग्यशाखा पैङ्गी इति कश्चन ऋषिः तस्य नाम तत्र लभ्यते एवं उद्दालकः तस्यैव गौतमः अरुणः इत्यपि नामानि भवन्ति ईक्वल्स् इति यत् उक्तम् उद्दालकः इति कुत्रचित् गौतमः इति अन्यत्र एवम् अरुणः इति अन्यत्र लभ्यते एकस्यैव नामान्तरमेव तच्छाखा एका उद्दालकशाखा एकमस्ति एवं शतबलाक्षशाखा इत्येकं गजशाखा इति दृश्यते हास्तिकशाखा इत्यपि कुत्रचित् उक्तम् अतः गजो वा हास्तिको वा कश्चन शाखा प्रवर्तकः अस्ति ऋग्वेदे अनन्तरं बाष्कलिशाखासु भारद्वाजशाखा इत्येकं बाष्कलस्य शिष्यगणेषु तत्रापि त्रेधा विभागः आपनीपः इत्येकः पन्नगारिः इति द्वितीयः आर्जवः इति तृतीयः एवं त्रिभिः तत्र किञ्चित् किञ्चित् अंशे भेदः भवति किं सूक्तादनन्तरं किं सूक्तम् आगच्छेत् इत्यादिषु क्रमे कुत्रचित् विभागः अतिविरलस्थलेषु पदेष्वपि अक्षरे कश्चन व्यत्यासः एवं दृश्यते छन्दस्यपि कुत्रचित् विशेषः भवति कश्चित् पङ्क्तिं वदति कश्चित् तिष्ठुपं वदति एवं रूपेण अतः तत्र शाखासु भेदः एवं रूपेण सञ्जातः ऐतरेयशाखा इति श्रूयते वासिष्ठशाखा सुलभशाखा शौनकशाखा इति आहत्य 27 शाखानां नामानि किञ्चित् विवरणपुरस्सरं लभ्यन्ते इति अस्मिन् ग्रन्थे निर्दिष्टमस्ति तत् प्रतिपादितांशः सम्पूर्णः अपेक्षितश्चेत् तत्र कन्नडग्रन्थतः यत् ज्ञातव्यं भवति तत्र आचार्यः पैलः इत्यासीत् इति तेन प्रारभ्य उच्यते व्यासः वेदविभागसमये ऋग्वेदस्य कृते पैलं यजुर्वेदस्य कृते वैशम्पायनं सामवेदस्य कृते जैमिनिम् अथर्ववेदस्य कृते सुमन्तु नामानं च शिष्यान् परिगृह्य तेभ्यः
सर्वाः शाखाः उपदिष्टवान् तत्तद्वेदीय सर्वाः शाखाः एकैकस्मै शिष्याय उपदिष्टवान् अनन्तरं तेभ्यः ते विभागाः स्वशिष्येभ्यः विभिन्नप्रकारेण प्रवर्तिताः इति कृत्वा तत्र ऋग्वेदसमग्रस्य व्यासतः गृहीतवान् आचार्यः पैलः इति पैलः होता वसोः पुत्रः धौम्येन सहितः अभवत् तस्य सतीर्थ्यानां धौम्यादयः तस्य सतीर्थ्याः तस्य पितुर्नाम वसु इत्यस्ति सः होता होता इत्युक्ते ऋग्वेदस्य न केवलम् अध्ययनं कृतवान् यागादिषु हौत्रमपि तेन ऋत्वित्वेन होतृत्वेन कार्यं निर्वूढमस्ति तस्मात् तस्य अनुभवपर्यन्तं ज्ञानमस्ति इति तत्र निर्दिष्टं भवति अध्ययन अध्यापन यजन याजनादि कृतवान् इत्यर्थः अनन्तरं तत्र अन्ये तत्र निर्देशाः भवन्ति अहं केवलम् अत्र प्रदर्शयामि Kuruvariya. आम् So Daumya was the brother of Paila? No, you are the classmate. Oh, classmate. Oh, okay. सतीर्थ्यः इत्युक्ते सब्रह्मचारी Oh, okay. एवं भवति एकः प्रधानः तस्य नाम भवति तेनैव साकम् अन्येपि केचन प्रत्येकं वेदम् अधीतवन्तः व्यासात् अपि तु तेभ्यः एनं व्यासः चितवान् एषः भवतु प्रधानप्रवर्तकः इति अतः पैलः प्रधानप्रवर्तकः अपि तु तेनैव साकं धौम्यादय अन्येपि स्युः कुत्रचित् त्रिचतुराणां नामानि निर्दिश्यन्ते येषु मध्ये एष प्रधानः इति तत्र दृश्यते अतः तस्य पितुर्नाम वसु इति तेनैव साकं सहाध्यायी धौम्यः आसीत् इति अन्यच्च अनेन यज्ञेषु होतृत्वं निरूढमस्ति अतः निरूढवान् इति कारणेनैव तस्य प्राधान्यम् अभवत् इति तत्र अर्थात् निरूढमस्ति कृतश्चेत् निरूढः इत्युच्यते वह धातुः निर्वहति इति क्रियापदं लट्लकारे चेत् निर्वहति यदि क्तप् प्रत्ययः तर्हि निर्वहितः इति नोच्यते निरूढः इत्युच्यते हकारान्तानां धातूनां ढकार आदेश होढः इति सूत्रः अस्ति यथा मोहः इत्यस्ति मुह्यति इति क्रियापदं मूढः इत्येव तत्र क्तप् प्रत्ययान्तः एवं हकारान्तः धातुः सः अतः वह धातोः ऊढः इति शब्दः भवति यथा विवाहविषयेपि विवाहशब्देपि वि इति उपसर्गः वह धातुरेव तत्र किञ्चित् भारमस्ति कुटुम्बभारं कश्चित् वहति तस्य भर्ता इति नाम काचित् उह्यते सा भार्या इत्युच्यते one that is carried is the meaning for bharya one who carries is the meaning for bharta carrying is the dhatu for vaha now if a girl is not married then we call her anudha udha is someone who is married someone is there to carry her responsibility if it is not vivahita ityasmat vyudha iti uchyate samanya atha वह धातोः ऊढः इति निरूढं यज्ञे निर्वाहः कृतः हौत्रं निरूढं पैलेन so he created he took the responsibility he carried out his duty as a ritvik as a hota in yajnas that is what it means तर्हि तस्य अनुभवपर्यन्तं ज्ञानम् अस्ति इत्येव तेन उच्यते सः प्रयोगेणापि एतत् ज्ञापितवान् शिष्यान् प्रति बोधितवान् कथं यज्ञे ऋग्वेदिना हौत्रं कथं कार्यम् इति विषये सः दृष्टान्तरूपः अभवत् इति कृत्वा तत्र विशेषणानां तदेव तेन किमुच्यते होता इति शब्देन तेन हौत्रं यज्ञे निरूढं वसोः पुत्रः इत्यनेन पितुः नाम उच्यते धौम्येन सहित इत्यनेन सहाध्यायिनः नाम एवं रूपेण तत् केवलम् एकं पुस्तकमपि प्रदर्शयामि तत् कथम् अस्ति इति बहु विस्तरेण एतद् विद्यते अत्र पश्यन्तु एतत् फस्ट् वाल्यूम् 954 पेजेस् सन्ति अत्र तत् एवं 36 भागाः सन्ति 36 वाल्यूम्स् ऑफ सच बिग टोम्स ग्रेट अचीवमेंट तत्र यद्यद् अपेक्षितं सर्वं लभ्यते ऋग्वेदविषये तदर्थमेव आधारः अस्ति तत् प्रमाणानि एवं बोल्ड लेटर्स् मध्ये प्रदर्श्यते अत्र अस्ति अत्र एवं तत्र पैलविषये पेज नंबर 80 तः इंट्रोडक्शन एव 500 पृष्ठानि सन्ति
केवलम् उपोद्घातविषयः बहु प्रकार तत्र ऋग्वेदದ ಶಾಖೆಗಳು अत्र एवम् आचार्य बैलो होता वसोः पुत्रः धौम्येन सहितो भवत् बैलनु होतृವು ಇವನು ವಸು ಎಂಬವನ ಮಗನು धौम्यन संगಡ ಬಂದಿದ್ದನು ಇಂದಿದೆ एवं रूपेण तत्र विवरणम् अग्रे दीयते मया केवलं कः कृतवान् गुरुवर्य 36 volumes of this that was a big committee. There was a scholarly committee which was set up by the Mysore Maharaja. Jaichamarajendra Odayar got it done in Mysore in 1930s and 1940s. But I have known simply because the entire Vyakarana is written by my teacher. See, I learned Vyakarana from a scholar who was part of this. He has written more than 7,000 pages about the Vyakarana details. That is the reason this book and its value I have known. So he has given every word, its derivation, the grammatical rules, etc. And then the discussion about them. तदस्माभिः अग्रे द्रक्ष्यते नासदीय सूक्ते तत् प्रदर्शयामि कथम् अस्मात् ग्रन्थात् अस्माकं स्वरज्ञानं भवति प्रकृति प्रत्यय ज्ञानं भवति पदानाम् अर्थज्ञानं भवति इति अग्रे प्रदर्शयामि आगामी कक्षासु एतदेव अस्माभिः करिष्यते एकस्य सूक्तस्य सम्पूर्णतया विवरणं दास्यते प्रति पदं गृहीत्वा प्रत्येकस्य पदस्य प्रायः 10-20 सूत्राणि अपेक्षितानि एभ्यः सूत्रेभ्यः एवम् एतत् शब्दस्य प्रक्रिया अस्ति तैः सम्यक् प्रदर्शितम् अत एव एतत् पुस्तकं बहु अमूल्यम् अद्यत्वे प्रायः ऋग्वेदविषये इतः अतिशयितं किमपि नास्ति इति मम मतिः अपि तु भाषायाः क्लेशः भवेत् केषाञ्चन कन्नडभाषायाम् अस्ति इति क्लेशस्तु भविष्यति अपि तु एतद् यदि अन्यैः अनुवादादिकं क्रियते चेत् प्रायः उपकाराय स्यात् तत्तु अहं तत्र बहुत्र स्लैड्स् मध्ये संस्कृतभाषया कृतवान् किञ्चित् अन्येषाम् उपकाराय भवतु इति सोर्स् इस् हियर् तदर्थं मया एतत् प्रदर्श्यते एवं दृश्यते कुत्र अस्ति इति ज्ञातुं शक्यम् एवं तत्र बहवः अंशाः तत्र बहूनां नामान्यपि उक्तानि तत्र तत्सर्वं मया सङ्गृहीतम् अत्र प्रकाशस्य च वागीन्द्रः बभूव जयताम्रः तस्मात् तस्य आत्मजश्च प्रमतिः वेदवेदाङ्गपारगः प्रमतिः इत्यापि प्रायः अस्यैव नाम वा इति ग्रन्थकर्ता तत्र विचारः प्रवर्तितो अस्ति अतः एवं प्रत्येकस्य विषये तत्र विभागः अस्ति मया तु तत्सर्वं न वक्तुं शक्यते इति केवलं प्रदर्शितम् अत्र प्रायेण एतद् द्रष्टुं शक्यं शाखानां प्रवर्तनविषये पैलः सर्वेषां प्रथमस्तरे भवति तस्य शिष्यत्वेन इन्द्रप्रमतिः इति बाष्कलः इति द्वौ प्रथमस्तरे अभवत् तेषां प्रशिष्याः शिष्यप्रशिष्यक्रमेण विभिन्नशाखाः प्रवर्तितवन्तः इति ज्ञायते इन्द्रप्रमतेः माण्डुकेयः सत्यश्रवः सत्यहितः सत्यश्रियः एते सर्वे शिष्याः तैः विभिन्नशाखाः प्रवर्तिताः अत्र अस्माभिः पूर्वं प्रदर्शित 27 शाखा नामसु कैः किं कृतम् इति तत्र विस्तरेण लभ्यते तत्र 57 पृष्ठानि सन्ति केवलं तत् एकं प्रकरणं पञ्चमं प्रकरणं ऋग्वेदशाखाविषयकं तत्र एतत् सर्वं लभ्यते मया केवलं सङ्गृहीतम् तत्र बाष्कलस्य 4 एव दृश्यन्ते एकः प्रश्नः दौम्यः इत्युक्ते पाण्डवपुरोहितः वा तत्र एते ऋषयः चिरञ्जीविनो भवन्ति कल्पान्तं तिष्ठन्ति तैः कृतयुगारम्भे वेदाध्ययनं कृत्वा शाखा प्रवर्तनं क्रियते अपि तु ते अधिकारिपुरुषाः अतः तेषां मानुषायुर्वत् न भवति ते तु लोकहितार्थं तिष्ठन्ति विभिन्नकल्पेषु विभिन्नयुगेषु ते जनानां तावत् मार्गदर्शनार्थमेव सन्ति दौम्यः महाभारतेपि उल्लिखितो अस्ति महाभारते तत्समये एव यदा वनवासः अभवत् पाण्डवानां तत्समये एव वेदानां विभागोऽपि उच्यते यथा तत्समये महर्षयः आगत्य एतान् प्रति आश्वासनं ददति भवन्तः चिन्तां मा कुर्वन्तु तत्र कर्मणः गतिः गहना अस्ति अस्माभिः न ज्ञातुं शक्यते सुखदुःखयोः चक्रवत् परिवर्तनं ज्ञातमस्ति अपि तु भवद्भिः धैर्यं न हातव्यम् इत्यर्थे बहवः आध्यात्मिक अंशाः अपि ऋषिभिः उच्यन्ते तत्तत् समये तत्रैव एतदपि उच्यते अतः महाभारते उल्लिखितमस्ति रामायणेपि बहूनां ऋषीणां नामानि तत्र उल्लिख्यते यदा रामः वनार्थं गच्छति तदा
यात्रा दानम् इति गमनसमये बहूनां ऋषीणां दानादिकं करोति तत्समये ये ते ऋषयः एतत् शाखिनः इत्यादि तत्रापि उच्यते आचार्यस्तैत्तिरीयाणाम् इत्यादि उच्यते तत् एवं विभिन्नशाखा अतः उल्लेखः एकस्यैव बहुषु युगेषु यतः तेषां कल्पान्तस्थायित्वं शास्त्रेषु उक्तमस्ति एककल्पारम्भतः मन्वन्तरपर्यन्तं केचन कल्पपर्यन्तं केचन भवन्ति इति अतः विभिन्नसन्दर्भेषु तेषां नामानि तेषाम् उपदेशसंवादादिकं यद्यद् लभ्यते इतिहासपुराणेषु तत्सर्वम् अविरोधेन निरूढुं शक्यते। अस्तु सो शाखा इत्युक्ते वेदविभागः तत्र एवं चिन्तयन्तु वेदः अनन्तः इति पूर्वम् उक्तम् अस्माभिः तर्हि केनचित् स्वस्य वेदाध्ययनं कदा समाप्तम् इति ज्ञातुं शक्यम् इति प्रश्नः उदेति वेदस्तु वदति स्वाध्यायः अध्येतव्यः इति कियत्पर्यन्तम् अध्ययनं कृते वेदः अधीतः इति वक्तुं शक्यते इति पृष्टे तदर्थमेव व्यासः एवं कृतवान् उत्तमाधिकारिणः वर्षत्रये यावान् भागः अधीतुं शक्यते तस्य भागस्य एका शाखा इति कल्पनं तेन कृतम् उत्तमाधिकारिणः वर्षत्रये मध्यमाधिकारिणः वर्षषट्के अधमाधिकारिणः द्वादश वर्षेषु प्रत्येकस्य वेदस्य 12 वर्षात् अतिरिक्तम् अध्ययनं नेष्यते शास्त्रेषु अतएव धर्मसूत्रे एवम् उच्यते गुरुकुलवासेन वेदाध्ययनं करणीयम् इत्युक्तं गुरुकुलवासस्यापि कालमितिः शास्त्रेषु उच्यते कति वर्षाणि इति पृष्टे 12 वर्षाणि न्यूनातिन्यूनं मिनिमम् 12 वर्षाणि इति कुतः इति पृष्टे उत्तमाधिकारिणोऽपि चतुर्णामपि वेदानां प्रत्येकवेदस्य एकामपि शाखाम् अधीतुं 12 वर्षाणि अपेक्षितानि तदेव न्यूनतमत्वेन निर्दिष्टम् तर्हि 8 वर्षं ब्राह्मणम् उपनीत तर्हि 20 वर्षे व्रतसमापनं कृत्वा समावर्तनं कृत्वा गृहस्थाश्रमार्थम् आगच्छेत् इति धर्मसूत्रेषु उक्तम् तर्हि 12 वर्षेषु उत्तमाधिकारिणस्तावत् चतुर्णामपि वेदानाम् अध्ययनं शक्यते साङ्गानामपि अध्ययनं शक्यते शुक्लपक्षेषु वेदाध्ययनं कृष्णपक्षेषु वेदाङ्गाध्ययनम् इति क्रमेण शक्यते यदि कश्चन मध्यमो वा अधमो वा अधिकारी स्यात् तत्र आपुस्तम्भः स्पष्टं वदति अधमाधिकारिणोऽपि चतुर्णामपि वेदानाम् अध्ययनाय 48 वर्षाण्येव अधिकाधिकतया अपेक्षितानि मैक्सिमम् अतः 56 वर्षानन्तरं कोऽपि ब्रह्मचारी इति न वक्तुं शक्यते गुरुकुले अन्तेवासित्वेन न भवितुं शक्यते इति तेनोच्यते 8 वर्षं ब्राह्मणम् उपनयीत 20 वर्षे तस्य स्नातकव्रतं कृत्वा स पुनरागच्छेत् न चेत् अपि तु यदि केवलं वेदाध्ययनमेव करोति चतुर्णामपि करोति तर्ह्येव अग्रे सः तिष्ठेत् गुरुकुले नो चेत् सर्वेषामपि समाप्तं वा 20 वर्षे पुनरागच्छेत् इत्येव धर्मसूत्रेषु उक्तमस्ति अतः 12 वर्षाः ब्रह्मचर्यार्थं ज्ञानार्जनार्थं वेदाध्ययनार्थं क्लुप्ताः सन्ति शास्त्रेषु तर्हि तत्काले कियान् भागः अस्माभिः अधीतुं शक्यते तस्य एक शाखा इति नाम दत्तमस्ति अतः this content or the extent of the shakha is dependent on the duration in which that can be learned from a guru properly अतएव इदानीं तैत्तिरीय संहितायां 44 अध्यायाः सन्ति एवं ऋग्वेद संहितायां 64 अध्यायाः सन्ति अष्टाष्टकाः प्रत्येकम् 8 अध्यायाः इति तर्हि 64 अध्यायाः संहितायां 44 अध्यायाः ब्राह्मणे अनन्तरम् आरण्यकम् उपनिषत् मिलित्वा यत् प्रायः 100 चाप्टर्स् तत्र शुक्लयजुर्वेदेपि शतपथ ब्राह्मणम् इत्यस्ति चतुरुत्तरशतम् अध्यायाः सन्ति तत् प्रायेण एवम् एकं मानकं गृहीतं यु थिङ्क् अबौट् 10,000 मन्त्रास् हियर् तर्हि तस्य कृते कियान् कालः अपेक्षितः तावान् एकशाखात्वेन निर्दिष्टः अतः प्रारम्भे अनन्तं वेदं व्यासः पूर्वं चतुर्धा विभक्तवान् अनन्तरं तच्छिष्यास्तावत् प्रत्येकस्य कृते भवान् यद्भागम् अध्ययनं करोतु एषः एतत् करोतु एषः एतत् करोतु एवं विभज्य दत्तवन्तः अपि तु तत्तु तस्य कालापेक्षाम् अनुसृत्य
दत्ते काले कियदधीतुं शक्यते इति ज्ञानेनैव तत्र ग्रन्थस्य विभागः अध्यायादिरूपेण सूक्तादिरूपेण अनुवाकादिरूपेण विभागः कृत्वा उपदिष्टः। अतः शाखा शाखा नाम प्रायेण उत्तमाधिकारिणः वर्षत्रये अधीतुं शक्यः भागः। यदि अधमाधिकारी भवति 12 वर्षे तेन एतद् अधीतुं शक्यते। तादृशस्य पोर्षन् वैस् एतत् पोर्षन् कस्मिन् समये कीदृश अधिकारिणा अधीतुं शक्यते इति आधारेण विभागः कृतोऽस्ति। तत् मनसि आगच्छति चेत् तर्हि तत्र सर्वत्रापि संहिता ब्राह्मणार्णिक उपनिषदः तत्र निवेशिताः। यतः देर् आर् 2 applications, एकं गृह्यं द्वितीयं श्रौतं। गृह्यं नाम गृहे क्रियमाणम्, उपनयन विवाहादिकं गृह्यत्वेन उच्यते। गृहे वैयक्तिकरूपेण संस्कारार्थं वेदमन्त्राः यत्र अपेक्षिताः तत्र गृह्यसूत्रम् इत्यपि भवति। कल्पवेदाङ्गे गृह्यसूत्रम् इत्यपि भवति। प्रतिशाखं तत् गृह्यसूत्रं गृहे उपयोगं वदति। तस्य अन्यः नाम अस्ति एकाग्निकाण्डम् इति। एकाग्नौ औपासनाग्नावेव यत् कार्यं क्रियते एकस्मिन् अग्नौ क्रियमाणम् एकाग्निकाण्डम् इति। गृह्यं सर्वम् एकाग्निना क्रियते। एतत् अपेक्षया त्रेताग्निना यत् क्रियते तत् श्रौतम् इत्युच्यते। यज्ञ अग्निहोत्रादिकं दर्शपूर्णमासादि सोमयागादि तत्र उभयस्यापि कृते तत्र श्रौतसूत्रम् इत्येव उच्यते। अस्य गृह्यसूत्रम् इति नाम भवति। अतः प्रतिशाखम् एवं योजितं गृह्यकर्मार्थमपि मन्त्राः भवन्ति, ब्राह्मणानि विनियोगादिकं भवति, श्रौतकार्यार्थमपि भवति। अतः यः कश्चित् यस्याः कस्याश्चित् शाखायाः अनुसारी अस्ति तस्य स्वकीय गृह्य श्रौतकर्मणाम् अनुष्ठानार्थम् अपेक्षिताः अंशाः एकस्यां शाखायां विद्यन्ते। They are self-contained units which have both for the sake of learning plus for applying either domestically or for social use. The entire content is put in as a portion. It is a package. It has got 4 divisions. एतत्तु सामान्यं लक्षणं प्रति शाखायाः। प्रत्येकस्याः शाखा ईदृश्यः शाखाः अधिकं सन्ति। ऋग्वेदे 27 सन्ति, यजुर्वेदे 100 सन्ति, सामवेदे 1000 सन्ति इत्युक्ते तादृशविभागाः अधिकाः सन्ति न्यूनाः सन्ति इति भवति। अद्यत्वे काश्चनैव शाखाः लभ्यन्ते इति वदामः। यद्यपि सम्पूर्णतया सहस्रोत्तरं शाखाः आसन् वेदानाम्, अद्यत्वे प्रायः 10 शाखाः एव जीवन्ति। इत्युक्ते तस्य अनुष्ठातारः तावन्त एव सन्ति। यथा कश्चित् उपनयनं वा विवाहादिकं वा करणीयं, किं वेदः तस्य, तद्वेदस्य किं शाखीयः एषः, तत्रापि कः सूत्रकारः अस्य, तत्तत् सूत्रकारस्य सूत्रानुसारम् अनेन स्वकीयं कार्यं गृह्यं वा भवतु श्रौतं वा भवतु क्रियते इत्यर्थः। अत एव शाखाविभागः बहु प्रधानः। शाखाभ्य एव वेदानां रक्षणं शक्यम् इति चिन्तयित्वा व्यासेन एवं एतत् विभागः कृतः, तदर्थं व्यवस्था कृता तेन। अत एव तेषां नामान्यपि अपेक्षितानि। ईदृशाः महान्तः सन्ति, एभिः एतत् सर्वं परिरक्षणं, वेदपरिरक्षणं लोके प्रचलति। इदानीं चिन्तयन्तु, कस्यचित् स्वशाखापि न ज्ञाता, तथापि सर्वेषां नाम्नां यदि अस्माभिः उच्चारणं क्रियते, तेषां प्रति यदि अस्माकं गौरवम् अस्ति, प्रायेण कदाचित् अस्माकं सम्बन्धः तथा सङ्गच्छेत् येन अस्माकं तावत् एतदपि ज्ञातुं शक्यं भवेत्। अग्रे गत्वा कदाचित् अध्ययनस्यापि अवकाशः लभ्येत। अत एव ज्ञानस्य प्राधान्यम् अस्ति इत्युच्यते। अविदित ऋषिछन्दो दैवतेन मन्त्रेण न किञ्चित् करणीयम् इत्युच्यते। ज्ञाने प्रयत्नः विधेयः इत्यर्थः। ज्ञाते तर्हि प्रवृत्तिर्भवति, प्रवृत्त्या फलसिद्धिर्भवति, एवं रूपेण। अत एव येषां the significance of these names and the list is that it is worth knowing how an elaborate system of protecting and propagating Vedas were organized by Vedavyasa, and how that is still alive to this day, though in a very depleted stage. It's very much depleted today, but still at least there is some remnant. तदर्थमेव एतद् उच्यते अस्माभिः। अतः अस्य शीर्षिकायाः प्रयोजनम् एतदेव, कञ्चित् ज्ञातव्यं, ज्ञानेपि प्रयोजनपर्यन्तं यदा भवेत् तर्हि अस्माकं तदेव अत्यन्तम् इष्टं स्यात् इति। अतः येषां नामानि एवं तत् एकः
द्वौ वा चत्वारो वा अष्ट वा शिष्यान् गृहीत्वा प्रत्येकस्य कृते प्रत्येकां शाखाम् उपदिश्य तेन तदर्थमेव तत् चरणव्यूहे उक्तम् एते एकत्र गुरुकुले अध्ययनं कुर्वन्ति अपि तु विभिन्नप्रदेशान् प्रति गच्छन्ति तत्र प्रसारणं कुर्वन्ति तदर्थमेव स्थानान्यपि निर्दिष्टानि संपूर्ण भारतदेशे उत्तरदेशे के पश्चिमदेशे के स्युः दक्षिणे के स्युः पूर्वप्रान्तेषु के स्युः एवं विभिन्नप्रान्तेषु विभिन्नैः महर्षिभिः येषां प्रचारादिकार्यं प्रचलति तदर्थमेव शाखा इति नाम एकः वृक्षः अस्ति विभिन्नाः शाखाः सन्ति ते प्रसृताः भवन्ति तत्र तत्र फलं ददति एवं रूपेणैव अनन्तशाखस्य वेदस्य इति महाभारते उच्यते अनन्तशाखो वेदः इति तरुवत् वृक्षवत् अस्मान् रक्षति इत्यर्थः अत एव येषां नाम्नामपि अपेक्षा अस्ति किञ्चित् प्रश्नः तर्हि अग्रे गच्छामः तत्र पैलस्य इन्द्रप्रमतिः भाष्कलः प्रथमस्तरे आस्ताम् अनन्तरम् इन्द्रप्रमतेः माण्डूकेयः सत्यश्वः सत्यहितः सत्यश्रियः इति चत्वारः एकसमये तम् आश्रितवन्तः अनन्तरं तेभ्यः अन्ये तावत् देवमित्रशाकल्यः रथीरथ शाकपूणिः भाष्कलि भरद्वाजः एते त्रयः येभ्यः अग्रे अस्य प्रसारणं विभिन्नशाखारूपेण कृतवन्तः तत्र शाकल्यस्य एते पञ्च मुद्गलः गालवः कालीयः वात्स्यः शैशिरिः इति एतदेव अस्माभिः पूर्वम् उक्तम् एतत् कथं ज्ञेयम् इत्युक्ते तत्र प्रत्येकस्य शाकलस्य एवम् आसीत् एवं प्रत्येकस्य कृते कस्माच्चित् अन्येषाम् एतत् ज्ञानम् एवं प्रसृतम् इति ज्ञातुमेव एषा पट्टिका अस्माभिः विव्रियते एतत् ज्ञातव्यमस्ति प्रतिवेदम् एवं विभागः तस्मिन् पुस्तके चतुर्णामपि वेदानां विषये उपोद्घातः उक्तः अनन्तरं ऋग्वेदविषये एव विस्तरेण अनुवादादिकं कृतमस्ति अतः सर्वेषां कृते उपयुक्तं तत् पुस्तकं चतुर्णामपि वेदानां प्रत्येकवेदस्य संहिता ब्राह्मणादिकं शाखानां नामानि एतत् सर्वं सम्यक् सङ्कलितम् अस्ति अतः तद् मया तत् प्रदर्शितम् अपेक्षितम् इति यदि किञ्चित् authentically if we want to know it is better to go for a good source which is a compilation of various information अतः तत् पुस्तकं यतः अस्मत् गुरुचरणाः माम् एवमेव अध्यापितवन्तः एतत् कल्पना सम्यक् मनसि स्यात् तत्तु कुत्रचित् सम्पूर्णतया लिखितं ते उक्तवन्तः 30,000 पृष्ठेभ्यः अधिकम् एवं लिखितमस्ति भोः अतः एतदस्ति ज्ञातव्यं मया तत्र लिखितमस्ति इति अतः एव तेषां पुस्तकानि इदानीम् अस्माभिः पुनः प्रकाश्यन्ते अस्माकं न्यासतः इदानीं प्रथमम् अध्यायम् अहं मुद्रणार्थं सज्जीकुर्वन् अस्मि प्रदर्शयितुमेव केवलं there of course we are going much deeper into the derivation the processes the even a computer program for मनसि सम्यक्तया तस्य स्पष्ट कल्पना यावद् आगच्छति तावत् जनानां तत्र श्रद्धा भविष्यति अस्माकं धारणा अतः एव एतत् ज्ञातव्यम् इति तत्र कथं ज्ञातव्यम् इति विषये एवं रूपेण तत्र येषां नाम्नाम् एवं रूपेण किमपि डायग्राम् लब्धुं शक्यते तस्मात् ग्रन्थात् अस्माभिः उद्धर्तुं शक्यते एकं कृतमस्ति दृष्टान्तार्थम् एवं रूपेण मनसि यदि कल्पना आगच्छति तर्हि पूर्वजान् प्रति ऋषीन् प्रति अस्माकं गौरवभावः अवश्यं वर्धिष्यते अनन्तरम् अस्माकं कर्तव्यांशेपि किमपि अस्माभिः अवश्यं करणीयम् इत्यपि प्रचोदना भविष्यति इत्यर्थः शाखाविभागः एवमस्ति ऋक्शाखाः तत्र बहूनि प्रमाणानि तैः प्रदर्शितानि सन्ति 21 बाहुरुच्यम् एतत् चरणव्यूहे वर्तते 21 विभागवान् ऋग्वेदः इत्यर्थः बह्वृचः बह्व्यः ऋचः इति बह्वृचम् बह्वृचस्य भावः बाह्वृच्यम् बाह्वृच्यम् इत्युक्ते ऋग्वेदस्य सम्पूर्ण मितिः 21 21 प्रकारेण 21 शाखाः इत्यर्थः ऋक्शाखानां विषये बाह्वृचः 21 अथर्ववेदो नवधा तत्र केनचित् कारणेन शतक्रतुना वज्रघातिताः वेदशाखाः तत्र धर्मस्य ह्रासः प्रतियुगं भवति इति पुराणेषु श्रूयते एतद् वेदेषु अपि उच्यते कालभेदेन ज्ञानस्य संकोचो वा विकासो वा भवति इत्युच्यते ज्ञानस्य संकोचः कालक्रमेण भवति कथं भवति इत्युक्ते जनानाम् आसुरभावः अधिकः भवति तर्हि असुरैरपि वेदाध्ययनं कृत्वा तपादि आचरित्वा तैरपि वरादिकं गृह्यते अपि तु जनानां हिंसा तेन भवति
तथा यदा अधिकतया अधर्मस्य भूयिष्ठत्वं भवति तर्हि इन्द्रः वेदानपि शातयति, काश्चन शाखाः लुप्ताः भविष्यन्ति। यतः अस्य दुरुपयोगः अपि न स्यात्, सदुपयोगार्थं ते स्युः इत्युक्ते तेनैव दुरुपयोगोऽपि भविष्यति। अतः केनचित् कारणेन शतक्रतुर्नाम इन्द्रः वज्रघातिताः वेदशाखाः इत्युच्यते। देवतानां मन्त्राणाम् आविर्भाव तिरोभावे शक्तिरस्ति। कस्यचित् मन्त्रः आविर्भूयात् इति सः अनुगृह्णाति चेत् तस्य सः मन्त्रः दृश्यते। कस्मैचित् तिरोहितं स्यात् इति यदि चिन्तयति तर्हि सः नष्टः भविष्यति। एवं रूपेण तत्र ज्ञानसमये केवलम् एतदेव क्रियते। आवरणं वा स्यात् अनावरणं वा स्यात्, यदा अनावृतं तर्हि दृश्यते ज्ञायते, यत्र आव्रियते तर्हि न ज्ञायते। अतः बुद्ध्या एव कार्यं भवति, वेदस्य प्रवर्तनं वा तस्य नाशो वा। यद्यपि वेदः नित्यः, कस्मिंश्चित् समये केषाञ्चन एतन्न लभ्यते। यथा रामायणे उक्तम्, आञ्जनेयः ओषधिपर्वतं प्रति गच्छति, मृतसञ्जीवनीम् अन्वेष्टुं गच्छति। अपि तु तत्र समये तस्य सा ओषधिः स्वं न प्रकाशयति, गूहयति, अतः तस्य एतत् न दृश्यते। कुत्रास्ति इति ज्ञातुम् अशक्तः सन् सम्पूर्णं गिरिमेव आनयति इति वयं पश्यामः। अतः तेषां शक्तिरस्ति दर्शयितुं वा गूहयितुं वा। तदर्थमेव कदाचन वेदभागाः न दृश्यन्ते, अन्यस्मिन् काले पुनः दृश्यन्ते। एवं रूपेण अत एव शाखानां कदाचित् अधिकशाखानां लाभः अस्ति, दर्शनमस्ति, अन्यथा कदाचित् न भवति। तत्र अधिकारिभेद एव कारणम्, अधिकारिणां गुणभेद एव कारणम्। यदि सर्वे सात्विकाः अधिकारिणः तर्हि सर्वाः शाखाः दृश्यन्ते। यदि प्रचुरतया राजसास्तामसा एव अधिकतया भवन्ति, सात्विकानां ह्रासः भवति, तर्हि शाखानामपि ह्रासः भवति। एवं रूपेण एतदर्थम् उपयुक्त तत्र अवशिष्टाः सामबाह्वृतयोः 12 बाह्वृतस्य ऐतरेय बाष्कल कौशीतक जानन्ति बाहवी गौतम शाकल्य बाभ्रव्य पैंग मुद्गल शौनक शाखाः इत्यादि। तत्र चरणव्यूहे एतदप्युक्तं, कदाचित् किञ्चिदेव प्रचारे स्यात्, सर्वदा सर्वं भविष्यति इति न वक्तुं शक्यते। कृतयुगारम्भे सर्वम् आसीत्, तदेव आधारत्वेन स्वीक्रियते। अपि तु कृतयुगेपि शनैः शनैः गच्छता कालेन येषां ह्रासः भवितुं शक्यते। धर्मस्य ह्रासः धर्मप्रतिपादकवेदस्य ह्रासेन अनुमीयते इत्युच्यते। अत एव जनानां यत्र आर्जवमस्ति तत्र सम्पूर्णं प्रयोजनं तैः लभ्यते, यत्र तेषामेव कौटिल्यम् आगच्छति मनसि, तदनुसारं तत्र साधनेष्वपि ह्रासः भविष्यति, न्यूनता भविष्यति। अतः एवं तत्र अस्माकं दृश्यते शाखाविषये। अत एव एवम् एकत्रीकृतवान्। सर्वे ते बह्वृचाः पुष्पः एको भूत्वा 20तः भिन्नाः, तद्यथा शाकलाः बाष्कलाः माण्डव्याः इति। ते विभिन्नस्थानान् प्रति स्थानानि गत्वा तत्र प्रचारितवन्तः। किञ्चित् भेदेन तत्र तेषां शाखाभेदोऽपि, शाखानाम्नि भेदोऽपि विद्यते। तत्र 10 शाकलाः, 8 बाष्कलाः, 7 माण्डव्याः इत्ययं ब्राह्मण बह्वृचानां शाखा पुष्प एको भूत्वा 25 भिन्ना इत्यादि विभिन्न स्थानेषु एवं वाक्यानि लभ्यन्ते। शाकल्य बाष्कल कौथुमी सात्यमुग्री चारायण कठ माध्यन्दिन मौद पैपलाद बादरायण अंबष्टकृत ऐतिकायन वसु जैमिन्यादीनाम् अज्ञानदृष्टीनां 67। अन्यैः अज्ञातस्यापि ज्ञातुं शक्तिः एवं 67 प्रधान ऋषयः सन्ति। चतुर्ष्वपि वेदेषु विभिन्न शाखाः ते तत्तत् समये प्रवर्तयन्ति। ते पश्यन्तोपि ते जगतः निरीक्षणं कुर्वन्ति, तेषां प्रवृत्तिः कथमस्ति, कदा किं तत्र तेषां प्रकाशः स्यात्, किम् अप्रकाशः स्यात् इत्यपि ते विचिन्त्य एतदर्थमेव तेषां लोकसङ्ग्रहार्थं लोकोपकारार्थं तेषां स्थानमपि आयुः दत्तमस्ति, ज्ञानं दत्तमस्ति, शक्तिरस्ति, तेषां शाप अनुग्रहेषु तेषां शक्तिरस्ति। तद्वारा जनान् तेषां मार्गदर्शनं कृत्वा सम्यक् सुपथा नयन्ति इत्येव उच्यते। अतः एवं तत्र
एवम् अस्माकं ग्रन्थेषु उपलभ्यमान उदाहरणेभ्यः एतत् ज्ञायते। विभिन्नशाखाः सन्ति, शाखानां प्रयोजनमस्ति, स्थानभेदमस्ति, कालभेदेन तेषां ह्रासवृद्ध्यादयः भवन्ति। कलियुगानन्तरं सर्वे वर्धन्ते, कलियुगः पुनः आरभ्यते इत्युक्ते नष्टानां सर्वेषां पुनः चैतन्यम् आगतमिव, पुनः ते सर्वे प्रचारपथे आगच्छन्ति। अत एव चक्रवद् एतत् प्रचलति ज्ञातव्यं। तदर्थमेव शाखानाम् अपेक्षा। तत्र ऋग्वेदस्य 7 शाखाः भवन्ति। कुत्रचित् विभिन्नस्थानेषु विभिन्नग्रन्थेषु विभिन्नकालिकेषु एवं दृश्यते। तर्हि कदाचित् 27, कदाचित् 21, कदाचित् 10, अन्यथा 7, इदानीं 2 एवं रूपेण कालभेदेन ग्रन्थभेदेषु दृश्यते। मया सर्वं नोद्धृतं, तस्मिन् ग्रन्थे उक्तमस्ति। एतत् प्राचीनग्रन्थेषु एवमस्ति, अनन्तरं बौद्धग्रन्थेषु अपि वेदानां शाखाविभागः उक्तोऽस्ति इति तैः प्रदर्शितं। ग्रन्थस्य स्थाननिर्देशपुरस्सरं तैरुक्तं। There is a good reference. They have given in the end the reference from where what is taken. तेन किं ज्ञायते इत्युक्ते एतस्य क्रमशः तत्र ह्रासः सञ्जातोऽस्ति, अपि तु पुनरपि एतत् उज्जीवयिष्यते, एतदपि अतः तत्र क्लेशोऽपि न स्यात्, केवलं कर्तव्यदृष्टिः अपेक्षिता इत्यग्रे वक्ष्यते। अस्माकं स्वकर्तव्यम् इति ज्ञायते। लोकविषये अस्माभिः चिन्ता न करणीया। स्वस्व अनुष्ठानं सम्यक् भवति चेत् लोकं सर्वं सम्यगेव भविष्यति इति तत्र अग्रे अस्माकं सन्देशः लभ्यते। तत्र ऋग्वेदस्य 7 शाखाः भवन्ति। तद्यथा आशुलायनाः, शाङ्खायनाः, साध्यायनाः, शाकलाः, बाष्कलाः, उदुम्बराः, माण्डूकाश्चेति एकस्मिन् ग्रन्थे एवं दृश्यते। चतुर्धा व्यभजत्तांश्च 24 पुनः शतधा एकधा चैव तथैव। किमपि पृष्टं वा? ओके। तथैव च सहस्रधा कृष्णो 12धा चैव पुनस्तस्यार्थवित्तये चकार ब्रह्मसूत्राणि येषां सूत्रत्वम् अंजसा। अत्र एवं चतुर्धा व्यभजत् इत्यारभ्य व्यासेन कृतं वेदविभागं वदति। चतुर्धा पूर्वं ऋग्वेद, यजुर्वेद, सामवेद, अथर्ववेदत्वेन, तांश्च 24 पुनः एतत् ऋग्वेदे, शतधा च एकधा चैव एतत् यजुर्वेदे, अनन्तरं तथैव च सहस्रधा सामवेदे, कृष्णः 12धा चैव अथर्ववेदे 12धा। एवं पुनः तस्य अर्थवित्तये वेदार्थज्ञानार्थम् अर्थवित्तिः, वित्तिः नाम ज्ञानम्, अर्थज्ञप्तये चकार ब्रह्मसूत्राणि व्यासः बहुधा एवं लोकोपकारं कृतवान् अस्ति। येषां सूत्रत्वम् अंजसा। सम्यक् एवं लोके समीचीनज्ञानस्य प्रचारार्थं व्यासो भूत्वा व्यासाय विष्णुरूपाय इत्युच्यते। भगवान् लोके वेदप्रवर्तनम् एवं कृतवान्। एवं ऋक्शाखानां 5 मुख्यविभागाः सन्ति। एतेषां शाखानां 5 विधाः: शाकलाः, बाष्कलाः, आशुलायनाः, शाङ्खायनाः, माण्डूकेयाश्चेति। तत्र शाकलशाखासु 5 शाकलशाखासु देवमित्रस्तु शाकल्यः, महात्मा द्विजसत्तमः, चकार संहिताः 5, बुद्धिमान् पदवित्तमः, तच्छिष्याः भवन् 5, मुद्गलो गोलकस्तथा खालीयश्च तथा मत्स्यः, शैशरेयस्तु 5मः। एवं रूपेण तेषां नाम तैः प्रमाणान्यपि दत्तानि। अतः मया एवं एकस्य कृते सम्यक् यदि दृश्यते, एवम् अन्येषामपि अभ्यूहितुं शक्यते। एवं देवमित्रस्तु शाकल्य संहितां ताम् अधीतवान्। चकार संहिता 5 शिष्येभ्यः प्रददौ। अन्यस्मिन् ग्रन्थे एवं विष्णुपुराणे एवं दृश्यते। एवं रूपेण तत्र तैः वेङ्कटेश्वर प्रस्मुद्रितम्, आनन्दाश्रम संस्करणम् इत्यपि तैः तत्र लिखितं। कस्मिन् एडिशन् मध्ये कथं लभ्यते इत्यपि। अतः यद्यपि तेषां भेदः स्यात्, तथापि स्थूलरूपेण किं वक्तुम् इष्यते इति तु समानं सर्वत्र। कुत्र कुत्रचित् डीटेल्स् मध्ये भेदोऽपि स्यात् इत्यर्थः। तत् कालभेदेन परिह्रियते। पूर्वस्मिन् काले एवमासीत्, गच्छता कालेन किञ्चित् न्यूनमभवत्, यदा व्यत्यस्तमभवति इति ज्ञातव्यम्। एवम् अस्य कृते बहुत्र श्लोकाः तैः प्रदर्शिताः सन्ति। मुद्गलो गालो गार्ग्य शाकल्यशैशिरिस्तथा 5 शौनकशिष्यास्ते शाखाभेदप्रवर्तकाः। प्रत्येकः शाखाभेदस्य प्रवर्तकः। येभ्यः एतत् ज्ञायते, अत एव अस्माभिः यत् प्रतिपाद्यते तस्य कारणं विभिन्नानां प्रमाणानां परिशीलनेन एवं मनसि अस्माकं निर्णयः भवति। तत्र मुद्गलशाखाविषये महान् ऐन्द्रं रत्नवत्याम् अग्निं वैश्वानरं स्तुतं
मन्यते शाकपूर्णिस्तु भार्म्यश्चैव मुद्गलः भार्म्यश्वश्चैव मुद्गलः इति निरुक्तादिषु अस्माकं दृश्यते। तत्र विभिन्न अध्यायेषु ऋषीणां नामानि तेषां सूक्तानि विवरणं तत्र क्रियते यास्केन। तत्र बहवः अन्ये नैरुक्ताः वदन्ति एतत् अस्मिन् सन्दर्भे एवं सञ्जातम् इति। तत्र सन्दर्भविषयमपि ते वदन्ति, तस्मादपि किञ्चित् ज्ञायते। आयङ्गौः इति यत् सूक्तं सार्पराज्ञी स्वयं जगौ तस्मात् सा देवता तत्र सूर्यमेके प्रचक्षते मुद्गलः शाकपूर्णिश्च आचार्य शाकटायनः इत्यादि विभिन्न अध्याय येषां कुत्र उल्लेखः इति एवं प्रदर्श्यते। एते अस्मिन् विषये शाखाप्रवर्तकाः तेषाम् अभिप्रायेण एषा ऋषिः एतत् छन्दः एतत् देवता इत्यादि ज्ञानं भवति। तत्र इतिहासमाचक्षते इति कुत्रचिदस्ति। मुद्गलो भार्म्यश्वः ऋषिः वृषभञ्च द्रुघणञ्च युक्त्वा संग्रामे व्यवहृत्य आजिं जिगाय। कयोश्च स्पर्धा अभवत्, कश्चित् जितवान् अन्यस्य पराजयः अभवत्। एवं रूपेणापि तत्र तदर्थमेव तत्र मया सम्पूर्णतया तत्र न उल्लिखितं, ग्रन्थे सम्पूर्णं लभ्यते। गालवशाखाविषयेपि आचार्य देशशीलनेन यदुच्यते तस्य तद्विषयता प्राप्नोति। इको ह्रस्वः आङ्यो गालवस्य प्राचाम् अवृद्धात् फिन् बहुलम्। एते तु पाणिनिसूत्राः सन्ति, सूत्राणि सन्ति। पाणिनिसूत्रेषु बहुत्र ऋषीणां नामानि तेन उदाहृतानि। परशतं नामानि तत्र गणपाठे अस्माकं लभ्यते। पाणिनिना ऋषीणां नामानि स्वीकृत्य तन्नाम्नः सिद्ध्यर्थं बहूनि सूत्राणि विरचितानि। एतन्नाम अस्मात् सूत्रात् एवं लभ्यते। अत एव तद्धित प्रत्ययाः इति ये सन्ति ते प्रायेण केवलं नामस्वेव अधिकतया प्रयुज्यते। अपत्यार्थक नामशब्देषु कस्य अपत्यं कः, कस्य गोत्रीयः कः, तस्य गोत्रनाम्ना तस्य नाम कथं निर्देष्टव्यम् इत्यर्थमेव अध्यायद्वयं प्रायेण चतुर्थ पंचम अध्यायाः अष्टाध्याय्यां तद्धितप्रत्ययविषयाः एव सन्ति। तद्धितप्रत्ययानां प्रधानं प्रयोजनं नामशब्दनिर्वचनसमये एव। अपत्यार्थक नाम अपत्यार्थकं वा भवतु अन्ये अर्थापि सन्ति। यः तत्र प्रवर्तितवान् पदक्रमादिकम् एवं तस्य प्रवचनादिकं कृतवान् एवं रूपेण। अत एव एतत् सूत्रं तत् ज्ञापयति। पाणिनेः सूत्रे गालवस्य इत्युक्तमस्ति। प्राचाम् अवृद्धादित्य तत्र अगार्ग्य काश्यप गालवानाम् इति कस्मिंश्चित् सूत्रे अस्ति। गार्ग्यः काश्यपः गालवः लोपशाकल्यस्य ऋतो भारद्वाजस्य इत्यादि बहूनि नामानि तत्र पाणिनिनापि उल्लिखितानि। ते सर्वे वेदशाखा प्रवर्तकाः। अत एव वेदांगे व्याकरणे पाणिनिः तान् उद्धरति। तस्यां शाखायाम् एवमस्ति, अन्यस्यां शाखायाम् अन्यथा भवति। यजुषि ऋक्षु सामसु इत्येव विभज्य वदति। यजुर्वेदे कश्चन प्रयोगः एवं भवति। यथा अनुस्वारविषये वदति यजुर्वेदे गम् इति शब्दः प्रयुज्यते। हगं सश्यु चिषते इति वयं वदामः। स एव मन्त्रः ऋग्वेदे हंसश्यु चिषते इत्येव उच्यते। हंसः इत्येव शब्दः। यद्यपि हंसशब्दस्य यदा ऊष्म अनुस्वारस्य परतः ऊष्म अक्षरं भवति तर्हि तस्य अनुस्वारस्य गकारयोजनं भवति इति यजुर्वेदे नियमोऽस्ति। अपि तु तेनापि एतद् उल्लिखितं। पाणिनिनापि यजुषि एवं भवति, ऋक्षु एवं भवति, सामुषु एवं भवति, गानसमये कश्चन विशेषः भवति इत्यादि उच्यते। अत एव एतत् सार्वत्रिकं प्रामाणिकम् इति ज्ञापयितुं वेदाङ्गेष्वपि लभ्यते, सूत्रेषु लभ्यते। अनन्तरं तत्तद् ग्रन्थेषु तैः उल्लिखितमस्ति। महाभारते, विष्णुपुराणे तथा चरणव्यूहे इति ततः प्रमाणम् उद्धृत्य एते निर्दिष्टवन्तः। नेदम् अत्र पश्यन्तु। गालवायेव ह्रस्वान् प्रयुञ्जीरन् प्राक्षु चैव हि फिन् स्यात्। गालवशाखायां ह्रस्व एव प्रयुज्यते। स एव मन्त्रः दीर्घेण अक्षरेण अन्यशाखायां योज्यते। तद्यथा जमदग्निर्वाये तत् पञ्चमम् अवधानम् अवाद्यत् तस्मान्न अजामदग्न्यः पञ्चावत्तञ्जुहोति। अद्यापि इदानीम् अनुष्ठाने एतद् दृश्यते। यथा श्राद्धादिषु प्रत्याद्यिकश्राद्धकरणसमये यदि यजमानः जामदग्न्यः अस्ति, यथा अद्यत्वे श्रीवत्सगोत्रम् इति वदामः, तत्र भार्गव चावन आप्नुमान और्व जामदग्न्य पञ्चाऋषयः श्रीवत्सः इति। तेषां पञ्चाऋषयाणां श्राद्धहोमकरणसमये तत्र चरुहोमः क्रियते।
चरुहोमे पंचधा अवदानं करणीयम् अन्येषां चतुर्धा एव इति दर्व्यां पूर्वं घृतेन अभिगारणं क्रियते अनन्तरं तत्र चरोः होमार्थं तस्मात् किञ्चित् अवद्यति इत्युक्ते just pick out a small portion through the thumb अंगुष्ठेन यावता विचालयित्वा तत् अन्नं गृह्यते तस्य अवदानम् इति न द्विरवदाय सकदभिगार्य इति सर्वेषां जामदज्ञानां त्रिरवदाय सकदभिगार्य इति मिलित्वा पञ्च भवेत् अद्यापि अनुष्ठाने एवं दृश्यते पंचमम् अवदानं जमदग्निर्वा अवाद्यते तस्मात् न अजामदग्निः पंचावत्तं जुहोति अन्येषां कृते चतुर्वत्तं जमदग्नीनां तु पंचावत्तम् एवं रूपेण विभागः अनुष्ठानेपि दृश्यते अतः एतद् अपेक्षितम् एतद् निर्णायकं भवति नेदम् एकस्मिन् अहनि समापयेत् इति हस्माः जातुकर्ण्यः समापयेत् इति गालवः कस्मिंश्चित् कार्यम् अन्यस्मिन् अहनि अपि परे अहन्यपि करणीयम् इति जातुकर्ण्यः वदति गालवस्तु एकस्मिन्नेव अहनि समापनीयम् इति वदति श्राद्धेषु अन्ते एवं भवति श्राद्धांग तर्पणमेकमस्ति श्राद्धांगतर्पणं तद्दिने एव कैश्चित् क्रियते परे अहनि अन्यैः क्रियते तत्र शाखाभेदे एव कारणं परे अहनि कुर्यात् इति जातुकर्ण्यः वदति तस्मिन्नेव दिने समापयेत् इति गालवः वदति शाखानुसारम् अनुष्ठानं भवति एवं रूपेण सभायां ऋषयस्तस्यां पाण्डवैः सह आसते पवित्रपाणिः सावर्णः भालुकिः गालवस्तथा बहवः एते ऋषयः महाभारते उल्लिखिताः सन्ति पाण्डवानां सभासु एते आसन् भवद्भिः पृष्टं धौम्यविषये अन्येषां विषये अस्ति अत्र सभायां ऋषयः पाण्डवैः सह तस्यां सभायाम् आसते के आसन् इत्यत्र सावर्णः भालुकिः गालवः इत्यादयः पवित्रपाणयः आसन् इति महाभारतेऽपि दृश्यते अतः सर्ववेदप्रवर्तकाः पाण्डवानां सभासु आगच्छन्तः तान् उपदिशन्तः अनुगृह्णन्तः दृश्यन्ते शालीयशाखाविषये एतत्तु प्रतिशाखाविषये तत्तदृषयः कुत्र उल्लिखिताः इति ज्ञानार्थम् एवं शालीयशाखाविषयेपि आशलायनः इति गायनः उपगवः उपमुन्यवः शालीयः गार्गीयः वात्स्यः शालीयः इत्यादि तत्र गणेष्वपि गणपाठेषु बहूनां नामानि दृश्यते श्रौतसूत्रेष्वपि तेषां नामानि उद्ध्रियन्ते एवं कात्स्यशाखा बहु अल्पम् अक्षरमस्ति किञ्चित् बृहत् करिष्यामि यद्वा एतदेव अधिकं कुर्मः अन्यथा जूम कर्तुं शक्नोति व्यू ऑप्शन अस्ति किल तत्र जूम किञ्चित् दृश्येत वात्स्यशाखा काठकं कालापकं गार्गकं वात्सकं मौदकं पैपलादकम् इति तत्र प्रतिनाम कुत्र कुत्र दृश्यते इति तैः प्रदर्श्यते अतः एते शाखाविशेषाः आसन् तेषां कृते प्रमाणानि सन्ति इति तत्र प्रदर्श्यते शैशिरीशाखाविषयेपि ऋग्वेदे शैशिरीयायां संहितायां यथाक्रमं प्रमाणम् अनुवाकानां सूक्ते शृणुतशाकलाः येषां तु लोकेशन् दे आर् अवैलबल् इन् द बिब्लियोग्रफी इन् द रेफरेन्स् इन् द एण्ड् मया तत्र न योजितम् येषाम् एते कुत्र सन्ति इत्यपि तस्मिन् पुस्तके प्रदर्शितमस्ति अतः कस्मिन् ग्रन्थे कुत्र उल्लेखः अस्ति अतः एतत् शाखा विद्यते इति ज्ञातुं शक्यं छन्दोज्ञानम् आकारं भूतज्ञानं छन्दसां व्याप्तिं स्वर्गामृतत्वप्राप्तिम् अस्य ज्ञानार्थम् इदम् उत्तरत्र वक्ष्ये शास्त्रमखिलं शैशिरीये इति शैशिरीयस्य कृते बहुत्र एवं सन्दर्भाः दृश्यन्ते शाकल्ये शैशिरीयके शैशिरीये समाम्नाये व्याडिनैव महर्षिणा जटाद्याः विकृतिः अष्टौ लक्ष्यन्ते नातिविस्तरम् तत्र अष्टविकृतयः इति सन्ति ते सर्वे तेन तत्र सूत्ररूपेण विलिखिताः सन्ति अतः शैशिरीयस्य कृते एवं प्रमाणं लभ्यते एवं शैशिरीयशाखा परिमाणविषयेपि तत्र सम्पूर्णतः तैः लिखितम् एकं चार्ट् रूपेण प्रदत्तमस्ति कति अष्टकाः अध्यायाः तत्र मन्त्राः इत्यादि अस्ति इत्यर्थं मया एतत् उक्तं ग्रन्थे तु तद् द्रष्टुं शक्यते तत्र एवं यदि पश्यामः एतत् अस्माभिः दृष्टं पूर्वं
एतत् टेबल् तत्र मया प्रदर्शितम् एवम् अग्रे तैः एतत् पट्टिकापि दत्ता विद्यते कति मन्त्राः सन्ति अतः एतत् सम्पूर्णम् उपयोक्तुं न शक्यते इति मया किञ्चित् त्यक्तमस्ति अपि तु मूलमस्ति तत्र सभायाम् आसते इत्यर्थः शैशिरी शाखा तत्र पश्यन्तु अनुवाकाः पञ्चाशीतिः सूक्तानि 17,100 वर्गाः 6,200 मन्त्राः 10,417 एवं रूपेण शैशिरीयशाखायाः परिमाणं प्रायः अद्यतनशाकल्यशाखाम् अनुसरति एवम् आसीत् इत्यपि ज्ञायते तद्विषये ते अनुवाक अनुक्रमणे ऋक्पादिशाख्या इत्यादयः एतद्विषये वदन्ति इति कृत्वा एतदस्ति इति ज्ञायते ब्रह्माण्डपुराणेपि शैशिरस्य विषये किञ्चित् उक्तम् एवम् अनन्तरं शाकल्यसंहिता विषये उच्यते शाकल्यसंहिता सैव अद्यत्वे बहु प्रसिद्धा उपयुक्ता अस्ति शाकल्यस्य संहिताम् अनुप्रावर्षते शाकल्येन सुकृतां संहिताम् अनुनिशम्य देवः प्रावर्षत् तत्र अनुः इति अनु इति उपसर्गः विद्यते अनु इत्यस्य कर्म प्रवचनीयम् इत्यपि एकं प्रयोजनमस्ति यत्र क्रियापदेन साकं न प्रयोज्यते तत्र तस्य कर्म प्रवचनीयत्वम् इति भवति इट बिकम्स एन एडजेक्टिव टू द एक्टिविटी कर्मणः प्रवचनीयम् अस्मात् किञ्चित् कर्म कथं कृतम् इति वक्तुम् उपयुज्यते तत्र अनुः अनुर्यत्समया इति सूत्रमस्ति 1484 पाणिनीयसूत्रं तत्र दृष्टान्तत्वेन एवं प्रदर्शितं कदाचित् वृष्टिः नासीत् तर्हि वेदपारायणं कारितं पारायणानन्तरं वृष्टिः सञ्जाता इत्यर्थः तत्र शाकल्यसंहितामनु प्रावर्षते तत्र किमस्ति शाकल्यसंहिता पारायणं कृतं कैश्चित् तदनुसृत्य तस्य समनन्तरमेव सम्यक् वृष्टिः अभवत् तत्र शाकल्यशब्दस्य उपयोगः शाकल्येन सुकृतां संहिताम् अनुनिशम्य देवः प्रावर्षते एवं तत्र व्याकरणसूत्रेषु दृष्टान्तत्वेनापि वैदिकपर्जन्यहोमादयः दृष्टान्तत्वेन प्रदर्श्यन्ते अतः तस्मिन् काले एतद् बहु प्रसिद्धमासीत् जनानां ज्ञातमासीत् अथ ऋग्वेदाम्नाये शाकलके तत्तु अस्माकं सर्वानुक्रमण्यां प्रारम्भे विद्यते कात्यायनेन उक्तं शाकल्योच्चारणं शाकलकं शाकल्येन उक्तस्य ग्रन्थस्य शाकलकम् इति नाम भवति व्याकरणरीत्या कथं केन प्रत्ययेन शब्दनिष्पत्तिः इति वचनसमये उपयुज्यते शाकल्यदृष्टे पदलक्षमेकं सार्धञ्च वेदे 3सहस्रयुक्तं शतानि चाष्टौ दशकद्वयञ्च पदानि षट्चेतिः चर्चितानि total number of words in Shakalya Shakha it is given in terms of words here 1,63,826 so this much is the total number of words in Shakalya Shakha tavat paryantam vistarena uktam Shakalya drishte padalaksham ekam sardhancha trisahasra yuktam 53 sardham ityukte 1.5 lakh plus 3,000 trisahasra yuktam Shatani cha ashtau another 800 to add to the dashakadvayam 26 so 826 3826 153286 will be the total number of words iti charchitani evam padanamapi sankhya paryantam tatra granteshu asti yadi samrakshitam tari samyak jnayate न रक्षितं चेत् अद्य न लब्धुं शक्यते तदेव लुप्तम् इति वदामः नष्टमस्ति इदानीं न लभ्यते एकपञ्चाशत् ऋग्वेदे गायत्र्यः शाकलेके कति गायत्री छन्दसि सूक्तानि सन्ति एकपञ्चाशत् ऋग्वेदे 51 सूक्ताः आर् फुल्ली इन गायत्री छन्दः तथा छन्दो विषये वा भवतु ऋषि विषये वा मंत्र विषये तत्र उल्लेखाः सन्ति ता एताः नवसङ्ख्याः द्विपदाः शाकल्य संहितायाम् आम्नाताः तत्र केषाञ्चन मन्त्राणां पादद्वयमेव भवति तेषां द्विपदाः इत्युच्यते तर्हि मन्त्रद्वयं मिलित्वा केचन एकमन्त्रत्वेन संख्यां कुर्वन्ति अपि तु तेषां पादद्वयत्वमेव अस्ति इति कृत्वा तत्र संख्यायां 2 padas make out 1 mantra you don't have to combine 2 mantras for making 4 padas एवं रूपेण एतद् भवतु महोदय मूलभूत प्रश्नः अस्ति पदं भवता उक्तं खलु पदं मन्त्राणि सर्वे मिलित्वा भवति खलु सन्धि समेत भवति खलु
पद तत्र एकः पदपाठः भवति वेदस्य सर्वस्य संहितायां पदपाठोऽपि अन्यः भवति एकः संहितारूपेण सन्धिसहितः एकः तस्य संहितापाठः मूलपाठः इति वदामः अग्निमीळे पुरोहितं यज्ञस्य देवं मृत्युजम् इति अग्निम् ईळे पुरोहितं यज्ञस्य देवं मृत्युजम् होतारं रत्नधातमम् इत्यादि उच्यते तत्तु सर्वस्य वेदस्य संहितावत् पदपाठोऽपि भवति पदपाठे एव संख्यानं भवति counting is done from the padapatha. Many times a word can be hidden. You will not be, for example, bhakshehi. Bhakshehi is a word in Taittiriya Samhita. Bhaksha a ihi is the padapatha for that. Bhaksha eti ihi iti padapatha. Bhaksha plus a bhaksha. Bhaksha plus ihi bhakshehi. So you will not be able to make out what are the different constituent words. So there is always a padapatha with all the mantra. Only then we will be able to know where to split. Number one. Number two, there is an important reason for the padapatha. To get the meaning of the word, you should know with the natural accent of the word. This natural swara will change during sandhi. In Samhita, what you see will not be the swara for the individual word. But meaning is with the accent of the word. So we require a padapatha. So all Vedas have a padapatha. Every Samhita has padapatha. And there is a kramapatha which will tell you how to combine two words. So progressively you can make the Samhita from the Padapatha. So Samhita, Pada, Krama, up to these three they are Apurusheya. In one camp, some others feel only Samhita is Nitya Apurusheya. Pada and Krama are done by later rishis. Like there are both views. There is one view which says up to Kramapatha, the rishis saw it, including the word split, including the meaning with their proper accent. That is mantra darshanam. Rishibhihi mantra darshana samaye mantranam padaswarupamapi sakshat kritam padaswarupad arthajnanam bhavati anmayah karishyate. Etat agre, in the next class I will take up. I will take up the Nasadiya Sukta where I will show you how the mantra is, how the padapatha is, how we use the padapatha to make it a sentence, get the meaning and then use the grammar etc. to understand. Atha padapatha prathakteya vartate. An independent complete text. You can see in our site also. In our website also you can see Samhita Mulapatha is given, Padapatha is given, Kramapatha is given. All three for all the 10,552 mantras. It is available in the website also. So counting words is done from Padapatha. In fact, searching also. You want to search for a word, you should search in Padapatha, not in Samhita. Because there will be change in action, change in the form because of Sandhi. Yeah. Atha Padapatha etat gananam kriyate. Gananartham, Sankhyanartham, tadarthame Padapatha vidyate. Anyatra kasminnapi granthe Padapatha prasaktaya nasti. Sutreshu pi nasti. Brahma Sutreshu bhavatu, Gitayama bhavatu. Anyatra kutrapi shastreshu padachhedah na kriyate. Tattu na adhiyate. Padachhedah kriyate apitu adhyena paramparaya atra adhyenameva na samapyate. Yadi padajnanam nasti. Padapatha api adhyetavya. Kramapatha paryanta tadarthameva kramanta adhyayi. Gananta adhyayi ityuchyate chet. Krama paryantam tena adhitam asti. Yadva jata ghanadikam api adhitam saha janati katham sandhyadikam karaniyam iti janati ityartha. Vedadhyena samaptav api etat ekam manakam asti. Kasyachit padajnanam asti va na va. Bahutra asmabhi drishyate purohitaihi yajana samaye grihe agatya kinchit karyam te karayanti. Bahutra prayah taihi shabdaha अन्यथा तत्र विभज्यन्ते. यदि शब्दस्य पदज्ञानं कस्यचित् नास्ति, कस्यचित् पुरोहितः क्रमान्तं वेदाध्ययनं न कृतवान् चेत् किं स्यात्? तत्र मन्त्रस्य विच्छेदं यदि क्रियेत तर्हि यजमानेन वक्तुं न शक्यते. अनेन विभज्य पदपदरूपेण यदि वक्तव्यं भवति तर्हि तत्समये उदुत्यं जातवेदसं देवं वहन्ति केतवः इत्यस्ति. उत उत्यम इति पदत्रयं तत्र. उदुत्यम इत्यस्य उत उदिति उक्त्यम जातवेरसमिति जातवेरस. जातवेरस मध्ये न विभक्तव्यं. यदि कस्यचित् ज्ञानं नास्ति तर्हि मध्येपि सः विभजेत्. यद्वा असाधुरूपेण विभागः भवितुं शक्यते. तदर्थमेव क्रमपर्यन्तम् अध्ययनं विधिकृतम् इति तत्र शास्त्रेषु निर्दिश्यते. यतः पदस्य प्रत्येकतया स्वरज्ञानं
तेषां सन्धिरूपेण कथं योजनं संहितायां भवति एतदुपयोगि ज्ञातव्यं वेदाध्यायिना इति। अत एव वेदेषु एषः विशेषः पदानां पृथक्तया पाठः भवति तत्र गणनं क्रियते कति पदानि इति तेषामपि संख्या कुत्रचित् धार्यते धारणाध्ययने तेषां कृतेपि कस्मिन् अनुवाके कति पदानि सन्ति इत्यपि संख्या काचित् तेनैव साकमपि योज्यते पुरुषसूक्ते अपि भवति पुरुषसूक्ते एवमस्ति तत्र पूरुषः पुरो घृतो जायते घृतो कल्पयन्नासन्द्वे च इत्येकं वाक्यं तत्र अध्ययनकाले अध्याप्यते तत्र द्विसप्तति वाक्यानि सन्ति यजुर्वेदे इत्यर्थः तस्य पूरुषः इति दशमवाक्यस्य अन्तिमं पदं पुरः इति 20 वाक्यस्य अन्तिमं पदम् एवं रूपेण every 10th sentence the last word is taken and they are put into a sequence just to see you don't miss something. You can keep counting, something is not left out. Similarly in Samhitas for every 50 words the 50th word 100th word 150th word etc they are added together. See, there are long passages, so suppose something is missed out, you can count out and see. That is the greatness, the extent to which care was taken to see there is no distortion, to see there is nothing lost. अतः वेदेषु तावत् अन्यत्र कुत्रापि तादृशी व्यवस्था न दृश्यते केवलं वेदेषु Guruvarya, so from what you're saying, if you have long passages or probably for every passage, for making sure we don't make a mistake, for every 10 verses or 20 verses, they take the last word and they make a mnemonic series. Yes, it's a mnemonic series. Sure. Exactly. It is precisely a mnemonic series. And it is done at 3 levels. One within every Anuvaka, then for all Anuvakas strung together, then for each Prashna in a Kanda like that. So at different levels it is done. In Samaveda, even the count of Swaras is mentioned. How many Udattas, how many Anudattas, how many Swaritas. That is called Dhari Sankhya. So you should not even miss number of actions even to that depth. The granularity is so deep. It is so granular that at no stage we permit any distortion or corruption because it is orally transmitted. एतत् ज्ञातव्यं कर्णपरम्परया यदा एतत् प्रवर्तते तर्हि किमपि न लिखितं भवति लिखितं नास्ति यदि श्वः द्रष्टव्यं चेत् धार्यं मनसि अतः विस्मृतिः न स्यात् अन्यच्च यः वेदाध्ययनं करोति तस्य स्मृतिरपि सम्यक् भविष्यति एतत् वेदेन स्मृतिर्वर्धते स्मृत्या वेदः रक्ष्यते एतत् परस्पर उपकारकम् अस्ति तत्र समीपकाले कुत्रचित् अस्माभिः दृष्टं कश्चन ICU मध्ये आसीत् ICU मध्ये भवन्नपि कश्चन वैदिकः सम्पूर्णमेकम् अनुवाकं विना दोषं सः वदति तत्तु by reflex action he has done अजानता तेन उक्तमस्ति अपि तु न कोऽपि दोषः आसीत् तत् तावत् पर्यन्तं it's a practice, it's a kind of it becomes second nature like that is the only way it was protected for thousands of years and across a large area by a number of people. तदेव तत्र वेदेषु यदस्ति तत्तु अन्यत्र न लभ्यते तावता जागरूकैः तैः रक्षणं कर्तव्यम् इत्यर्थः. So I have heard of a system called Baitakshari. Yes, Bait is some kind of text. There are number of books in every shakha. I have also tried to produce some Bait books. We have in our trust also we have collected many of those manuscripts. Bait tries to tell you in every Anuvaka how many letters are there. That is, Agnim has got 2 letters, Ile is 2 letters. Evam Rupena Prati Padasya Aksharanam Ganana Bait Grantheshu Diyate. Here we have found word count. There is also a letter count. It comes to 4,32,000 letters in Rigveda. The entire mantras put together come to 4,32,000 letters, alphabets. That is, syllable count also is done. Here it is word count. Padad Achiricha Aksharanam api Ganana Klete. Tadarsam Bait Sankhya ityasti Bait Tattu Katapaya Sankhya Rupena Granthas Santi, Lakshana Granthas Santi. So they have to interpret them using the Katapaya system. That is, letters denote numbers. So they use these letters to tell you, and okay, it starts with this Kanda, this Prashna, this Anuvaka, then some sequence of letters. It is difficult to remember, but if you remember them, if you know the significance, it is possible to remember. So that is how someone can count and find out. So yeah, there was a very elaborate system of protection in propagation. That is something which is unparalleled.
अन्यत्र कुत्रापि न दृश्यते कस्मिन्नपि ग्रन्थे कस्मिन्नपि देशे ईदृशं तावत् यथा दीर्घचक्षुषा कार्यं कुत्रापि न दृश्यते अतः एतत्तु ज्ञातव्यं कति जनाः कस्मात् कालादारभ्य अनन्तकालादेवम् अनादि अनन्तत्वेन वेदः अस्ति इत्युक्ते तदर्थं वी शुड फाइंड सम प्रूफ एते तावत् तत्र निरूपणरूपेण भवन्ति अस्मात् एतत् सिद्धं भवति एतद् अवश्यम् आसीत् यत् पर्यन्तं जनाः ज्ञातवन्तः अद्यापि केचन सन्ति प्रायः 5 वा 10 वा स्युः अपि तु अद्यापि जनाः सन्ति ये विवरितुं शक्नुवन्ति इत्यर्थः भवतु अतः एतत् किञ्चित् अग्रे साधयामि चाट् मध्ये कानिचन प्रश्नानि सन्ति चाट् मध्ये प्रश्नः अस्ति पश्यामि चाट् कुत्र अस्ति अप्रगीत मंत्र साध्य गुणनिष्ठ गुणाभिधानं शस्त्रं भवद्भिः शस्त्रम् इत्युक्ते आयुधार्थे एतत् तत्रत्यं लक्षणं गुणनिष्ठ गुण अभिधानं देवतायाः गुणं विद्यते सः गुणी गुणे निष्ठं गुणस्य अभिधानं मंत्रसाध्यम् अपि तु अप्रगीतं प्रगीतं चेत् स्तोत्रं तत्तु सामगायैः क्रियते एतत्तु तत्र अनुक्रमणिकायाम् उक्तमस्ति शस्त्रं नाम किम् अप्रगीतं मंत्रसाध्यं गुणनिष्ठ गुणाभिधानं तस्य शस्त्रम् इति नाम इति अन्यत् आचार्य मे बी इट इज आउट ऑफ कॉन्टेक्स्ट व्हाट इज कंडक्टिंग सम एक्सपेरिमेंट्स फॉर वेदमंत्रास एफेक्ट ऑन डिफरेंट एबिलिटीज ऑफ ह्यूमन लाइक मेमोरी अटेंशन एक्सेट्रा एतत्तु शक्यते कर्तुं बहुभिः तत्र क्रियते एवम् अस्ति प्राचीन काले योगाभ्यासोऽपि वेदाभ्यासेन साकमेव चलति स्म अस्माकम् एके तत्र व्याकरणाचार्याः आसन् NT श्रीनिवास अय्यङ्गार्याः इति बेङ्गळूरु मध्ये आसन् ते संस्कृतभारत्याः अपि प्रारम्भकालात् ते आलोचकाः आसन् ते तेषाम् अड्वैसर्स् अभवन् संस्कृतपाठशालायां वैयाकरणाः महाप्रसिद्धवैयाकरणाः ते तावत् वदन्तः आसन् मया दृष्टमस्ति ते शिरसासनं कर्तुं शक्ताः आसन् तैः शीर्षासनं क्रियमाणम् आसीत् ते वदन्ति स्म एतत्तु मेधावर्धनार्थं स्मृतिवर्धनार्थं एतत् बहु उपयुक्तमस्ति प्राचीनकाले शुक्लयजुर्वेदस्य माध्यन्दिनशाखायाः शतपथब्राह्मणे 400 अध्यायाः सन्ति तदर्थं शतपथम् इति नाम आगतं तस्य अपि तु तस्य सम्पूर्णस्य धारणार्थं बहु क्लेशोऽस्ति अतः सर्वे माध्यन्दिनीयाः शिरसासनं नियमेन ज्ञात्वा तेनैव साधयन्ति स्म तस्य स्मरणम् इति शतपथब्राह्मणस्य सम्पूर्णं स्मरणम् अद्यापि बहुभिः एवम् उच्यते पुस्तकं विना वक्तुं न शक्यते अतः बहु विस्तृतोऽस्ति अन्यच्च एकरूपाः मन्त्राः बहुत्र आगच्छन्ति कुत्र आगतं कुत्र आरभ्य कुत्र गतम् इति ज्ञातुं क्लेशः भवति अतः पुस्तकरूपेणैव अद्य अध्ययनादिकं प्रचलति किन्तु प्राचीनकाले तन्नासीत् तर्हि तैः एतत् तत्र बुद्धेः वर्धनं बहुभिः सूक्तैः शक्यते तत्र अथर्ववेदे कानिचन सूक्तानि सन्ति मेधावर्धनानि इत्येव मेधा नाम पवर् ऑफ रिटेन्शन स्मृतिः मेधाशक्तिवर्धनार्थमेव कानिचन सूक्तान्यपि सन्ति तेषु प्रयुक्तानां शब्दानां तत्र प्रतिपाद्य देवतानां च सा शक्तिः अध्येतुः स्मरणशक्तिं वर्धनं तैः शक्यते एतत् परीक्षितुं शक्यते कैश्चित् कथमपि अस्ति मया स्मर्यते बेल् लाब्स् जनाः USA मध्ये बेल् लाब्स् जनाः प्रायः 30 वर्षेभ्यः पूर्वं तैः एतत् सर्वं याज्ञवल्क्यशिक्षाम् आधारत्वेन स्वीकृत्य प्रत्येकस्य अक्षरस्य कृते he has given a non-human time invariant standard for every alphabet हकारतः हकार पर्यन्तं 6 वर्णाः तेन उद्धृताः प्रत्येकस्य कथम् अस्य अक्षरस्य वर्णस्य उच्चारणं स्यात् इति पृष्टे एषः प्राणी अस्मिन् ऋतौ अस्मिन् काले यथा शब्दं करोति तथा करणीयम् इति तेन 66 वर्णविषयेपि प्राणिनां पशूनां वा भवतु पक्षिणां वा भवतु तेन दृष्टान्ताः दत्ताः तर्हि तैः बेल् लाब्स् जनैः तत्तत् सर्वं न्याचुरल् एन्विरान्मेण्ट् मध्ये गत्वा रेकार्ड् कृतम् ऑडियो रेकॉर्डिंग कृतम् अस्ति तैः तदनन्तरं there was a workshop of Vedic scholars to understand is it the right pronunciation. Yes. Next, about the duration of every letter. Then different animals make sounds for varying durations.
Now, he has specified that only because, in fact, कुत्रचित् तेन उक्तं प्रातःकाले यथा वदति तथा वक्तव्यम्, मध्याह्ने सायङ्काले च भेदः अस्ति, तत्सर्वं कुत्रचित् रेकार्ड् कृतं। वर्षचतुष्टयपर्यन्तं वेल् आफ् जनैः स्पीच् रेकार्डिङ्ग् कृतमासीत्, केवलं वेदशिक्षाः आधारेण। तत्र पाणिनिना तावता विस्तरेण नोक्तं, याज्ञवल्क्येनैव बहु विस्तरेण उक्तं। शुक्लयजुर्वेदशिक्षा माध्यन्दिनशाखायाः कृते याज्ञवल्क्यशिक्षा इति विद्यते। मयापि तद्विषये एकं लेखनं लिखितम् अस्ति, I can share that with you people. शिक्षाशास्त्र एंड एक्सपेरिमेंटल फोनेटिक्स इत्येव अस्माभिः एतत् कृतं। 1995 मध्ये इंडियन इन्स्टिट्यूट ऑफ साइंस मध्ये एतत् प्राचलत्। तत्समये मया एतत् प्रस्तुतम् अस्ति। शास्त्रेषु किमुक्तं तेषां लक्षणम् एवम् अस्ति, तत् वेदपाठिभिः एवम् उच्यते इति। अनन्तरं दे in fact recorded number of Ganapati to recite the same mantra and find out whether they use it for the same duration. And one very interesting finding was, across 1,000 different people, a hrasva had 318 milliseconds as the time without variation. This is something they found. Hrasvasya kalah kaha iti prishta. Then they said, okay, let us go by what Panini has said. Go get the animal sound, see whether somebody is replicating it. Tatta karyam prachalati. Shakyate kastam. Some Vedic scholars have reservations about conducting experiments. Yes. तत्र एक्सपेरिमेंट कथं भवेत् इत्यत्र भिन्नाभिप्रायः भवितुमर्हति। कः कुर्यात्, कुत्र कथम् इति तत्र तु ममापि कश्चन अभिप्रायः अस्ति। अपि तु ऋषिभिरेव कृतमस्ति। ऋषयः विज्ञानिनः एव, तत्र सन्देहो मास्तु। तत्र विज्ञानं कथं स्यात् इति, somebody should be wearing a lab coat is not necessary. For somebody to be called a scientist, you should not be wearing a lab coat, or you should have a laboratory or instrument etc. Microscope or whatever. विज्ञानिनः विज्ञानिनो भवन्ति, ऋषयः एव अत्युत्तम विज्ञानिनः। तैः परीक्षैव मया पूर्वस्मिन् दिने उक्तं, केनचित् परीक्षितं ज्वाला आगमिष्यति वा न वा इति। एतदपि एक्सपेरिमेंट भवति। केन कथम् एतत् परीक्ष्यते, अनुसन्धानं कथं क्रियते, परीक्षा कथं भवति इत्यत्र वैविध्यं शक्यते। पाश्चात्यैः यत् क्रियते तत् सर्वं समीचीनम् इति नोच्यते, अस्माभिरपि करणीयम्। मम प्रतिचरणे कृतमिति मया उच्यते। तद्दिने एकस्य वृक्षस्य नीचैः कश्चन मन्त्रः यदि दिनद्वयम् अनुस्यूतरूपेण पठ्यते तर्हि तद्वृक्षं शुष्यति इति दृष्टमस्ति। अत एव एकस्य वृक्षस्यैव नीचैः स मन्त्रः प्रतिदिनं तत्र नोच्यते। अद्य एकवृक्षस्य नीचैः अन्यत्र अन्यस्मिन् दिने एवं रूपेण, नो चेत् मन्दिरादिषु, नो चेत् तटाकस्य पार्श्वे एवं रूपेण बहुतैः तत्समये प्रयतितं। प्रतिचरणे उक्तं येषां तत्र दहनमन्त्राः ये सन्ति, अन्त्येष्टिमन्त्राः ये सन्ति, ते गृहे नोच्यन्ते। अद्यापि मयापि गृहे नोच्यते स मन्त्रः। यस्मिन् दिने तस्य मन्त्रस्य पारायणं करणीयं, बहिरेव गत्वा निर्जने स्थाने एव उच्यते। तदर्थं परीक्षा एवं कृता इति मम प्रतिचरणे उक्तं। Definitely there are experiments, it is done already, it is being done by a number of people, but the way it should be done, how to specify the experiment, how to infer something, तत्र अस्माकं पाश्चात्यैः साकं भिन्नाभिप्रायः विद्यते। बहवः तदर्थं नेच्छन्ति। कश्चन पृच्छति एक्सपेरिमेंट कर्तुम् इच्छामि, मास्तु गच्छ इति जनाः सामान्येन वदन्ति। अपि तु स्वीयमेव तत्र प्रयोगं कर्तुं जनाः शक्नुवन्ति। स्वैरेव प्रयोगः कृत्वा दृष्टोऽस्ति। अद्यापि तादृशाः जनाः सन्ति। अवश्यं करणीयम्, अपि तु जनाः सम्यक् न लभ्यन्ते एकं। द्वितीयं तस्मात् वाट् टु इन्फर्, किम् अनुमेयम् इत्यत्रापि क्लेशः अस्ति। किञ्चित् दृश्यते तस्मात् किञ्चित् अनुमीयते। किम् अनुमातुं शक्यं, वाट् केन् बि द इन्फरेन्स् फ्रम् सम् अब्सर्वेशन्, तत्रापि क्लेशः भवति। अब्सर्वेशन् प्रायः can be even instrumented, let us say. Suppose we can even instrument. Now, how do you correlate? What means what? Okay, there is some, you take the pulse rate of somebody, let us say. What does the pulse rate convey? There is a problem. See, unless someone can establish a proper norm, just experiment for the sake of experiment does not help. And experiment has a negative side. It could not prove, so it is wrong. That way somebody can conclude. तदपि तत्र अपायः विद्यते। अतः तत्र क्लेश केचन तथैव नेच्छन्ति, मास्तु इति। अस्माकं श्रद्धा अस्ति, वयं तत्र विश्वासं कुर्मः। भवान् न करोति चेत् भवतु तावदेव इति वदन्ति।
अपि तु शक्यं कर्तुं कृतमस्ति जनैः, अपि तु कथं करणीयम् इति मया ज्ञात विद्वत्सु मध्ये अग्निहोत्रं रामानुजताताचार्याः इति केचन आसन्। ते तावत् 100 वर्षाणि अजीवन्, चतुर्णामपि वेदानां पारगः, बहु समीचीनतया ते तत्र प्रदर्शितवन्तः। पश्यन्तु, कस्यचित् जाण्डीस् इत्यासीत्, तस्य एते बहिः गच्छन्तः सन्ति, कश्चित् आगत्य वदति मम पुत्रस्य बालकः अस्ति, तस्य एवं रूपेण क्लेशः सञ्जातः, किमपि वेदमन्त्रेण परिहारः कर्तुं शक्यते वा इति पृच्छति। एते वदन्ति अहं बहिर्गच्छन् अस्मि, अपि तु इदानीं कः समयः इति पश्यतु, मध्याह्ने 2:00 तत्समये। तर्हि सः वदति एकं कुम्भं गृहीत्वा कुम्भे जलं पूरयित्वा एकं नारिकेलं निक्षिप्य भवान् तिष्ठतु गृहे, अहं 5:00 पुनः आगमिष्यामि। यदि ततः पूर्वम् अस्मिन् घण्टात्रयसमये तद् जलं पीतं न भवति चेत् तर्हि अहम् आगत्य किञ्चित् परिहारं वक्ष्यामि इति ते उक्त्वा गतवन्तः। अपि तु गमनसमये अहं किञ्चित् जपं करोमि इति तैरुक्तं। तर्हि एषः पश्यति गृहे कुम्भे जलं स्थापितवान्, क्रमेण तद् जलं सम्पूर्णं पीतं सञ्जातं, पुत्रोऽपि निवारितः। सः यदा पुनरागच्छन् ते दृष्टवन्तः एतत् समीचीनं सञ्जातम्, एतदर्थं कश्चन अनुवाकः विद्यते, अस्मिन् मन्त्रे एतदुक्तं तन्मया अनुष्ठितं, तत् तत्र कार्यकारी अभवत् इति ते उक्तवन्तः। एवं रूपेण तत् जनाः दृष्टवन्तोऽपि सन्ति। किन्तु तत्र हौ केन् दिस् हापन्, केन् यु गिव् मी फार्मुला इत्यादि न प्रष्टव्यम्। एवमस्ति, कार्यं करोति चेत् करोति, तत्र निरूपणे तावत् बहूनां this curiosity can kill something or over generalization. तादृश क्लेशार्थमेव जनाः प्रायेण एक्सपेरिमेंटेशन् इत्युक्ते मास्तु इति वदन्ति। यदि वेदज्ञैरेव वैदिकैरेव यदि डिज़ैन् क्रियते एक्सपेरिमेंट्, तर्हि चिन्ता न भविष्यति। तत् शक्यते कर्तुं। कदाचित् अग्रे एतत् मयापि दृष्टं मम प्रतिचरणैः औषधमेव न स्वीकृतं, तेषाम् आजीवनं यावज्जीवं ते औषधमेव न स्वीकृतवन्तः, अपि तु ते सर्वदा स्वस्थाः आसन्। यदि कदाचित् कश्चन अल्पः क्लेशः अभवत् तर्हि तदर्थं कः मन्त्रः वक्तव्यः इति ते जानन्तः आसन्। अतः यदि दन्ते क्लेशः तर्हि कश्चन मन्त्रः, शिरोवेदना अन्यः कश्चन मन्त्रः, एवं रूपेण प्रत्येकस्य समाधानमपि वेदादेव स्वीकृत्य ते सम्पूर्णं जीवनं यापितवन्तः। अपि तु तेषां तत् ज्ञानमस्ति, कस्मात् पदात् किं भवति तावत्पर्यन्तं तेषां ज्ञानमासीत्। तत्तु शक्यते, तदर्थं प्रयतितव्यम्। अतः अस्य प्रश्नस्य उत्तरं यस् अण्ड् नो बोत्। यस् वित् कण्डिशन्स्, नो आफ् कोर्स् अन्कण्डिशनलि, ठीक है, लीव् इट् केन् अपि शक्यम् इत्येव, चिन्ता मास्तु। So one question before we go, maybe you can answer next time if we don't have time. So bahavaha vadanti Veda Samhita iti Samhita tat padam tu samyak sarvesham hitam bodhayati iti अन्ये वदन्ति संहिता तु परसन्निकर्ष संहिता तस्मात् एव संहिता आगतः, यस्मात् पदपाठः अस्ति तत्र सन्धि न अस्ति, संहिता नास्ति, तस्मात् एव संहिता अर्थात् परसन्निकर्ष संहिता इति। परन्तु केचन वदन्ति न न तथा न, तत्र संहिता अर्थात् हितं बोधयति इति, तदेव संहिता। एतदेवं भवति। यदि इदानीम् एते दिस् एलेक्शन् कोड् आफ् काण्डक्ट् इत्यस्ति किल, एलेक्शन् कोड् आफ् काण्डक्ट् इति गवर्नमेंट रूपेण एडमिनिस्ट्रेशन् रूपेण किञ्चित् तत्रापि संहिता इति संहिता लागू होती है। तर्हि संहिता शब्दः तथा सर्वत्र न प्रयोक्तव्यः। वेदेषु परसन्निकर्ष संहिता इत्यर्थे एव संहिता शब्दः प्रयुक्तोऽस्ति। यतः वेदांगे व्याकरणे पाणिनिना एवम् उक्तं। परसन्निकर्ष सन्धिः इति लोके वदामः, पाणिनिना सन्धि शब्दः कुत्रापि न प्रयुक्तः। अष्टाध्याय्यां केवलं संहिता शब्दः एव प्रयुक्तः। संहितायाम् इति त्रिवारं तस्य सूत्राणि सन्ति। एकवारम् अच् सन्धि कृते, अचां दट् इस् ववल् सन्धि, तत्र संहितायां 6172 इस् संहितायाम्। एवम् अन्यत्र षष्ठाध्याये तृतीयपादे उदात्तादि सन्धीनां कृते संहितायाम् इत्येकमस्ति। अनन्तरं अष्टमाध्याये द्वितीयपादे अन्तिमसूत्रं तयोर्वावचि संहितायाम् इति, तत्तु व्यञ्जनसन्धेः कृते। अच्छन्धेः हल् सन्धेः तथा उदात्तादि स्वरसन्धेः कृते त्रिवारं पाणिनिना
सूत्राणि उक्तानि तृतीयमपि संहितायाम् इत्येव तेन प्रयुक्तं वेदे संहितायां यत्र अचः भवन्ति हलः भवन्ति यद्वा उदात्तादिस्वराणां योगः भवति तर्हि तेषां संहतं रूपं किम् इत्येव वक्तव्यं श्रुतावेव तैत्रीय उपनिषदि एवमस्ति ता महासंहिता इत्याचक्षते महासंहिताः इति श्रुतावेव संहिता शब्दः प्रयुक्तः अतः संहिता नाम वेदेष्वेव परसन्निकर्षे एव विना पदच्छेदं यदा उच्यते तत्र प्रातिशाख्ये तैत्रीय प्रातिशाख्ये एकं लक्षणमस्ति एकप्राणभावे इत्यर्थः with one breath how many words that you can tell that is said to be a samhita it is in one breath whatever number of words somebody can utter that is said to be a samhita parasannikarsa kiyat paryantam so he puts a limit till somebody can let out the breath and then start again अत्र तैत्रीय संहितायां षष्ठकाण्डे अस्ति सम्पूर्णः अनुवाकः उपपञ्चशतं पदानि सन्ति एकमेव वाक्यत्वेन वक्तव्यम् इत्यस्ति तत्र मध्ये विच्छेदो नास्ति प्राचीन उगमशं करोति देवो मनुष्यादिशो व्यभजन्त प्राचीन देवा दक्षिणा पितृ प्रतीचीं मनुष्या उदीचीं रुद्राः इति तावत्पर्यन्तं मया स्थाप्यते एकप्राणभावः एषः इति तेन उच्यते एकप्राणभावे कियदुच्यते तत् संहितात्वेन वक्तव्यम् इति अतः संहितायाः अन्यदपि किञ्चित् पृष्टमस्ति वा 6172 63 114 82 सूत्राणां तत्र संख्या दत्ता त्रिवारं पाणिनिना प्रयुक्तः तृतीयेपि अच्छन्दौ हल्सन्धौ स्वरसन्धौ च संहितायाम् इत्येव शब्दः प्रयुक्तः अतएव सन्धिः इति सामान्येन लौकिकपदं प्रयोक्तुं शक्नुमः पदानां सन्धिः संहिता अपि तु संहिता पूर्वमागता इति कृत्वा यदा मन्त्रदर्शनं भवति ऋषीणां प्रथमं संहितैव दृश्यते तदा संहितायामेव छन्दः अस्ति पदपाठे छन्दः नास्ति अपि तु वेदानां छन्दः प्राधान्यं यदा छन्दांसि इत्युच्यन्ते अत एव संहितातः पदस्य कृते पदपाठः अन्यप्रकारेण पुनः अध्येतव्यः भवति संहिता नाम तर्हि संहिता यत्र छन्दः भवति अपि च पदपाठः यत्र पदार्थः पदच्छेदः भवति तदेव इनफ किल बिकॉज क्रमपाठ तत्र तु कोऽपि नूतन अर्थः न अस्ति तत्तु मया एकस्मिन् ग्रन्थे वेदलक्षणविषये एवं लिखितमस्ति what is unique to kramapata which is not there in samhita and krama and pada this is the question tadartham vede eva evam uktam यदि पदद्वयं स्वीक्रियते अस्माभिः प्रथमं द्वितीयं प्रथमवारं द्वितीयं तृतीयं च अनन्तरं तृतीयं चतुर्थं च अनन्तरम् एवं रूपेण वाक्यसमाप्तिपर्यन्तं यदि प्रतिपदं सन्धिः क्रियते तर्हि किमस्ति मन्त्रदर्शनसमये पूर्वं संहिता आसीत् अनन्तरं पदपाठः तस्मात् उद्धृतः यतः छन्दः अपेक्षितः तत् सवितुः वरेण्यम् इति पदकाले विभक्तं तत् किं भविष्यति तत् इति उदात्तं सवितुः इति अन्तोदात्तं पदम् अपि तु संहितातः तत्सवितुः इति स्वरितः भवति पाणिनिना उक्तम् उदात्तात् अनुदात्तस्य स्वरितः इति तेन उक्तमस्ति तर्हि एतत् ज्ञानं कथं भविष्यति यदि कस्यचित् संहितायां सन्देहः तर्हि पदपाठतः तस्य निवारणं शक्यते एकस्मिन् पदे अस्ति चेत् शक्यते तत्र केचन सन्दर्भाः सन्ति पदत्रयं मिलित्वा संहितास्वरं निर्णयति तत्र क्रमपाठेनैव एतत् साधयितुं शक्यते तत्र यदि यथा मया पूर्वम् उक्तं भक्षेहि इत्यस्ति भक्ष प्लस् आ मिलित्वा भक्षा इत्येव सञ्जातम् अक्षरद्वयमेव इदानीमपि अनन्तरम् इहि इति पदम् अस्ति आ प्लस् इ मिलित्वा ए सञ्जातं भक्षेहि इत्यभवत् तर्हि भक्ष आ इहि इति पदे स्वरः भक्षशब्दे स्वरितः अस्ति आ इति उदात्तमस्ति इहि इति सर्वानुदात्तमस्ति अपि तु संहितायां भक्षेहि भक्षेहि मा विश इति मन्त्रः अस्ति अक्षरद्वयस्य उदात्तत्वम् अस्ति अपि तु तत्र पदज्ञानमपि न भविष्यति तृतीयं मिलित्वैव संहितायां पदं लभ्यते
continuously 2 at a time when you do, only then this is something like, see the partial differential equations when somebody uses in mathematics, you have multiple variables, all of them are varying simultaneously, but you consider one of them as varying and all others as constant conceptually. Then you study the effect of one of them, then study the next, etc. Similarly, Kramapada is equivalent to that. You consider one set of words at a time, one pair of words at a time, then form something. But this train is necessary to get the total word that is there. So there are a number of examples. I have written this out just to explain. Pratyekasya asadharanam prayojanam asti. Tasmadeva ekaikamapya apekshitam. Anyena charitartham nabhavati. It is not enough with only Moola Patha or only Padapatha. Up to Krama Patha we definitely need. And all the Vikritis are based on Krama. See, Ashta Vikriti Proktaha Krama Purva Manishibhi. Based on Krama only, all other Vikritis, all the 8 Vikritis have been ordained. Yeah, so that way. Can you forward the article to us? And there are a number of cases where Krama is, in Rigveda specifically, there is one case where 5 words together in Krama decide the mantras, Panchapa Krama. There is one Grantha called Kramadipika, but I am wanting to also publish it this year. We had a manuscript, we processed this. It was shown to Kanchi Shankaracharya at that time. He was very keen to ask me, you are Yajurvedi, do you know Rigveda? I don't know. Then you have seen the Lakshana, yes. Can you tell me where there is Panchakrama? I showed him this is where it is. I didn't know, but since we had the rules and we had implemented that, we said yes, this is the place. So it is important. Krama contributes uniquely, which is not found through Pada or Samhita. So that is necessary again. Your questions are welcome because it helps at least, make it out in a proper form. Yes, yeah, there are questions and answers, but they should be linked up and people should get it clearly. Okay. Can you forward the article you wrote, Guruvarya? Is it available? Can we see it? It is there in our website. Yeah, I'll just mail this up. That is in your website. Okay. I'll just check out. It is there in the site. Yeah, I had put them under downloads. That was in the parangshara.org. Anyway, I will just mail it to you people. That's not a problem. Dhanyavad. Send it to Sushruta and maybe you can share that. Yeah, that's fine. See, this is important to at least see. There has been efforts. There has been thinking in multiple directions, which has been useful. Not we don't know, but yes, there are continuous efforts. Today, tomorrow, it will continue, and it will keep us definitely better off. See, more and more investigation. It helps us know where we are. No problem if you don't know something. See, ignorance is not to be worried about. No issues. But efforts to get over that is definitely necessary. So we'll just maybe close it today. And next time I'll continue with this part. Okay, before closing, see this one can just go through. I'll just come back to the normal size. Go for the next, just to see how many are. So, Bhaskala Shakha, similarly, see, for each Shakha, this is just to tell you in which Grantha these names are actually found. This is, but it is important for later stage. I was thinking, I was told, Sai was telling me yesterday, there could be some assignment, etc. for the participants. Then we have shown some of them, the rest of them maybe you can try to make out and try to see a chart is made for the others or a similar effort is put in. See, that will make you at least dwell a little on what is being told or what is presented here. So this is one set. I have written, of course, page numbers 80 to 127 in the Mysore book, first volume. In the introduction, this is found kind of. So it is necessary for someone to at least see. If one of you can access or go through this Kannada thing, maybe it can help for the others. Dharmendra, are you aware of? Can you read Kannada? Of course, this book I can also share the PDF link. This book is there as PDF with us. All the 36 volumes. That is not a problem. It is there on the internet also. Archive, it is available. So Rigveda Samhita Kannada translation in 36 volumes. Mysore Palace edition. This is available. Okay. Acharya, Angleya किमपि अस्ति वा? Angleya वा? Angleya कोऽपि पुस्तकम् अस्ति वा? कन्नड एतत्तु इयता विस्तरेण कार्यम् अन्येन न कृतमस्ति. अन्यच्च तत्समये महाराजस्य तथा अभिप्रायः आसीत्. तथा the resources were organized by the Maharaja of Mysore. So it went through. It got finished. That is a great point about it.
Whatever was planned was completed and it is there before the people. Yeah, that is a, yeah, I don't see it in other languages, but it is worth translation to every Indian language, because it has so much of information. It is treasure of information. It's worthwhile. Anyway, I'll have to find time. It's quite I would like to. I would like to help, but I don't know Kannada. That is the problem. Yeah, that is. महोदय पुस्तकस्य सङ्केतं कुत्र Yeah, can I? Yeah. Sorry? पुस्तकस्य सङ्केतं कुत्र मिलिष्यति महोदय कुत्र मिलति तत्र अनिरुद्ध இந்த லிங்க் ஒண்ணு போட்டு விட்டுடா ஆர்கைவ்ல இருந்தாலும் சரி இந்த ஃபர்ஸ்ட் வால்யூம் இந்த புத்தகத்தோட லிங்க் we can put it up. Yeah, you can even take the OneDrive link from us. You use that link to download. I'll just send a OneDrive link from our side. You can download it, but of course those who can read Kannada, yes, they will only benefit. That is the sad part. It has got a very good index, a lot of detail, everything, good bibliography, that kind of thing. And done about 80 years back, 70, 80 years back is something. See, the level of scholarship then. And translation will be a project, right? Yeah, it is a worthwhile project. No, I'm just saying, you can try to see how to go about now. Even that is a worthwhile conceptual work to do for the people together. And see what help can be done. Or we can maybe engage some people, get this done. It can even be done for some portions kind of thing. Even that is okay. A few suktas somebody can take up. Okay, maybe some 10 suktas we choose. And for them, make it comprehensively available. Some such thing can always be tried out. Exercise can be just tried out as an assignment. But I'm saying, yes, there is a treasure and someone can benefit. And I am using, of course, in the class. That is why I did not go by any of the references given by them in the university. They had given a number of books. I said, okay, this is for the students. Let them get that and do. I will go by some system which is in practice today. It is a live tradition. And of course, I am the student of one of the architects of that translation. So that way I am aware of that. And of course, the personal link exists. That's not difficult. We will use it in the coming classes. Definitely, you will see the power of that in the coming classes. The Brahmana, Aranyaka, Upanishad, all of them are translated, including Nirukta. These 36 volumes contain complete Nirukta also is translated to Kannada. So that volume, that book is one of the very good model for anyone to do a proper, complete translation of a great work, a very voluminous work. They have done a good justice to that. There's no doubt. So I am also going to use that both in the Samhita, Brahmana, in all the cases. I have Sayana Bhashya. I will use the Sayana Bhashya, but Sayana Bhashya's translation is what is this book. The entire Rigveda Sayana Bhashya translation is there in this 36 volume, including Nirukta. Of course, that is not commented by Yaska, not commented by Sayana, but they have taken that also. What else? This is the link. Okay, you can just take this archive.org. There you find this. Yeah. Audio is also available. Actually, in that site, they have also put up the audio. Of course, still the language is Kannada. That is the only issue. If you can't read the text, there is audio also available. But the issue is, the audio also is Kannada. So that is, because the original is Kannada. That is it. Okay. This is to tell you, see, today also we don't lack resources. But only thing, how to utilize them, how to benefit from them is to be thought about. There is a concerted effort. Yes, we can become benefited out of that. There's no question. Just think about what I'm saying. See, my teacher said he was paid 75 paise per page and he earned about 5,000 rupees. This is in 1930s, 1940s. That is what he used to tell me when I was learning. And today, if you just see what is the worth of it, it may be a gold mine. No, that was the kind of commitment, that was the kind of Shraddha in the Vedic Vidya. That was the basic question. And we had scholars of that caliber then. Today, you can't even think of such scholars. No one teaches. See, no place is there where someone can get that amount of depth. We will see them. So, in the next classes, what I'm going to do, this you can continue. There's not much to worry about. Okay. I have just come to the, where were we? In Zoom. We were in the Shaka. Yeah. Just have to know. What happened? Yeah. Now, what I will go about Brahmana also. So, I have to just mention. Next time, I will mention about what Brahmana, the word means in the Vedas. So, that is Brahmana Shabdartha Vivaranam. This I will make.
And then of course where all it is used, again about that also a number of, then we will just, this is what is given to us kind of. The internal classification of Rigveda into Samhita, Brahmana, Aranyaka, Upanishad. This is what is we have done today. Of course, what is done for Samhita applies for Brahmana, Aranyaka, Upanishad, but varying number of Brahmanas, Aranyakas are there. That list is there in the previous slides. Okay. Then we will take up this one Sukta, Rig Samhita, Nasadiya Sukta 10:129 for full detailed reading. Then of course, select Rig Brahmana, one Panchika that has been prescribed. One Panchika is too big actually. One Panchika means 5 full chapters. Rigveda Brahmana has totally 40 chapters. Each is divided into 8 Panchikas of 5 chapters each. So first Panchika is first to 5 chapters. Second Panchika is 6th to 10th chapter. But 5 full chapters will take many days. So what I am going to do is one full chapter I will cover somehow and show you how this works kind of. One more we have the Bhashya fully transcribed. Maybe if somebody wants to try out, then that can be used to just take from the Sayana Bhashya. We have done the OCR, made it searchable, edited, and then kept the text. So that can be used for the class. I don't want anyone to see something which is not replicable tomorrow. Even after the course, that text that is searchable should be there for someone to even come back with feedback, can come anytime. So I will plan to have one full chapter. 6th chapter will fully cover in the course. 9th chapter we have it fully cleaned up. I'll just give you the table of content and then give the hint how one can go about kind of. Maybe that could be done as some kind of self-study if it is possible. But anyway, there is a Kannada translation of all of these also in that full set. But the only difficulty is the language there. Otherwise, yes, it's a good explanation and good effort to see with the references things are given properly. Okay. But I accepted this course to teach only because that good resource was available. And I was also anyway working on producing the works of my teacher, the Vyakarana detail. In fact, first chapter runs to more than 1,000 pages now. First chapter of Rigveda alone, his Vyakarana explanation alone I have taken. I have not taken Sayana Bhashya, I have not taken other detail. So much of detail he has packed. And Vyakarana, discussions about that, series of knowledge, language, lot of things he has covered in there. So that is something which we wanted to use this as a sample to at least put it out to some people how it hears kind of. So we will cover this further, next class onward. So I will take this Nasadiya Sukta first. It has only 7 mantras. There are only 150 words in them. There are also only 111 unique words without repetition. I will take Prathama Mantra, then Padapatha, then Padartha, Anvaya, Bhashya Vishesha, then Paschatya Drishti, Anuvada, etc. Then of course there are a lot of things which are enigmatic in that Sukta. The Duruha Srishtyadi Vishaya. So we have to compare that with different Vedanta darshanas, maybe Sankhya, maybe Vedanta, Mimamsa, Nyaya, etc. We will even do that because this is something which is very worthwhile, foundational. Then of course Adhunika Drishti Vishesha, if you have Big Bang or something, how does it compare, etc. So there we are going to have one full explanation about each word. How is it derived? What are the sutras used? This we are going to do. Last mantra I will just show it to you. There is my own teacher's actual contribution saying how every word can be derived, known. So this is the plan. We will go as per this further. I think then I close it for the day. Just continue next. Okay. Thank you. Bahut dhanyawad Guruvarya. Good. ధన్యవాదాలు గురువర్య. Good.